ताज़ा तरीन अपलोड्स की नोटिफिकेशन हासिल करने के लिए हमारे चैनल को सब्सक्राइब करें और साथ में दिए गए घंटी के निशान को दबाना ना भूलें। अथ द्वितीयोऽध्यायः भूगोल का विवरण। श्री मैत्रेय उवाच कथितो भवता ब्रह्मन् सर्गस्वायम्भुवश्च मे श्रोतुमिच्छाम्यहं त्वत्ता सकलं मण्डलं भुवः यावन्ता सागरा द्वीपास्तथा वर्षाणि पर्वता वनानि सरिता पुर्यो देवादीनां तथा मुने यत्प्रमाणमिदं सर्वं यदाधारं यदात्मकं संस्थानमस्त मुने यथावद् वक्तुमर्हसि। श्रीपराशर उवाच मैत्रेय श्रूयतामेतत् संक्षेपाद् गदतो मम नास्य वर्षशतेनापि वक्तुं शक्यो हि विस्तरः। जम्बोप्लक्षावयो द्वीपो शाल्मलश्चापरो द्विजा कुशाक्रौञ्चस्तथा शाक पुष्करश्चैव सप्तमः। एते द्वीपा समुद्रस्तु सप्त सप्तभिरावृताः लवणेक्षो सुरा सर्पिर्दधि दुग्ध जले समम्। जम्बोद्वीप समस्तानामेतेषां मध्ये संस्थितः। तस्यापि मेरु मैत्रेय मध्ये कनकपर्वतः चतुरशीतिसहस्रो योजनैरस्य चोच्छ्रयः प्रविष्ट षोडशाधस्तात् द्वात्रिंशत्मूर्धनि विस्तृतः मूले षोडशसहस्रो विस्तारस्तस्य सर्वशः। भूपद्मस्यास्य शैलसो कर्णिकाकार संस्थितः हिमवान् हेमकूटश्च निषदश्च दक्षिणे नीलाश्वेतश्च शृङ्गे च उत्तरे वर्षपर्वताः लक्ष्य प्रमाणो द्वौ मध्यो दशहीनस्तथा परे सहस्राद्वितयोस्द्रा च तावदित्वानिष्टते। भारतं प्रथमं वर्षं तथा किं पुरुषं स्मृतं हरिवर्षं तथैवान्यं मेरो दक्षिणतो द्विजा रम्यकं चोत्तरं वर्षं तस्यैवानुं हिरण्मयम् उत्तराकुरपश्चैव यथा वै भारतं तथा नवसहस्रमेकैकं मेतेषां द्विजसत्तमा इलावृतं च तन्मध्ये सौवर्णो मेरुरुच्छ्रितत् मेरुचतुर्दशं तत्तो नवसहस्रविस्तृतम् इलावृतं महाभागा चत्वारश्चात्र पर्वता विष्कम्भरचिता मेरुर्योजनायुतमुच्छ्रिता पूर्वेण मन्दरो नाम दक्षिणे गन्धमादनः विपुला पश्चिमे पार्श्वे सुपार्श्वश्चोत्तरे स्मृतः कदम्बस्ते सुजम्बूला पिप्पलो वट एव च एकादशतायाम पादप गिरिकेतवः जम्बोद्वीपस्त सा जम्बुर् नाम हेतुर्महामुने महागज प्रमाणानि जम्बवस्तस्य फलानि वै पतन्ते भूभृत पृष्ठे शीर्यमाणानि सर्वतः रसेन तेषां प्रख्याता तत्र जाम्बून्नदीति वै सरित् प्रवर्तते चापि पीयते तन्निवासिभिः न स्वेदो न च दौर्गन्ध्यं न जरानेन्द्रियक्षयः तत्पान स्वच्छ मनसां जनानां तत्र जायते। तेरामृतत्र सम्प्राप्य सुखवायुविशोषिणा जाम्बूनदाख्यां भवते सुवर्णं सिद्धभूषणम् भद्रा स्वं पुरवतो मेरो केतुमेलं च पश्चिमे वर्षे द्वेतु मुनिश्रेष्ठ तयोर्मध्यं मिलावृता वनं चैत्ररथं पूर्वे दक्षिणे गन्धमादनम् वैप्राजं पश्चिमे तद्वदुत्तरे नन्दनस्मृतम् अरुणोदं महाभद्रमसितोदं समानसम् सन्द्रास्तेत्यानि चत्वारे देवभोग्यानि सर्वदा शेताम्ब्यश्च कमुद्दश्च कुररे माल्यवास्तथा वैकङ्क प्रमुखा मेरो कुर्वता केसराचलाः त्रिकोटा शिशिरश्चैव पतङ्गो रुचकस्तथा निषदाद्या दक्षिणस्तस्य केसरपर्वताः शिखिवासा सवैडुर्य कपिलो गन्धमादनः जारुधे प्रमुखस्तद्वत् पश्चिमे केसराचलाः मेरोरनन्ततारिङ्गसु जठरादिष्वस्थिता शङ्खकोटोत्तरशभो हंसो नागस्तथा परः कालाञ्जाद्याश्च उत्तरे केसराचला चतुर्दशसहस्राणि योजनानां महापुरे मेरुरुपरि मैत्रेय ब्रह्मण प्रथिता दिवे तस्या समन्तस्तश्चाष्टो दिशासु विदिशासु च इन्द्रादिलोकपालानां प्रख्याता प्रवरा पुरः विष्णुपाद विनिष्क्रान्ता प्रावहितेन्दुमण्डलम् समन्ताद् ब्रह्मण पुर्या गंगा पतन्ति वै दिवः सा तत्र पतिता दिक्षो चतुर्धा प्रतिपद्यते सेता चालक नंदा च चक्षुर्भद्रा च वैक्रमात् पूर्वेण शैलात् सेता शैलं यान्त्यक्षिरागिरा ततश्च पूर्ववर्षेण भद्राश्वेनेति सार्वणम् तथैवालकनन्दापि दक्षिणे नेत्य भारतम् प्रयाते सागरं भूत्वा सप्तभेदा महामुने चक्षुश्च पश्चिमगिरे नतीत्या संकलस्ततः पश्चिमे केतुमालाख्यं वर्षं गत्वेति सागरम् भद्रा तथोत्तरगिरेन् नुत्तराश्च तथा कुरुन् अतीत्योत्तरं भूतिं समव्ययते महामुने आनील निषदायाम माल्यवद्गन्धमादन
तयोर्मध्यागतो मेरु कर्णिकाकार संस्थितः भारताकेतुमालाश्च भद्राश्वाकुरवस्तथा पत्राणि लोकपद्मस्य मर्यादाशैलबाह्यतः जठरो देवकूटश्च मर्यादा पर्वता बुभौ तौ दक्षिणोत्तरायामम् अवनीलकनिषादयतो गन्धमादन कैलासो पूर्वपश्चायता बुभौ अशेतिर्योजनायाम अवर्णावान्तव्यस्थितो निषदा पारयात्रश्च मर्यादा पर्वता बुभौ मेरो पश्चिम दिग्भागे यथा पूर्वे तथा स्थितो त्रिसिंहो जागृधेश्चैव उत्तरो वर्षपर्वतो पूर्वपश्चातयो वेणात् वर्णमान्तरव्यवस्थितौ इत्येते मुनिवर्योक्ता मर्यादा पर्वतस्तव जठराद्यस्थिरा मेरोस्तेषां द्वौ चतुर्दिशम् मेरो चतुर्दिशं ये तु प्रोक्ता केसर पर्वताः शेन्तान्ताद्या मुने तेषां मतेव हि मनोरमा शैलानामन्तरे द्रोण्या सिद्धचारण सेविता सुरम्याणि तथा तासु काननानि पुराणि च लक्ष्मी विष्णवग्नि सूर्या देवानां मुनिसत्तमा तास्वायनवर्याणि दुष्टानि वरकिन्नरे गन्धर्व यक्ष रक्षांसि तथा दैते यदान्नवाः क्रीडन्ति तासु रम्यासु शैलद्रोणी बृहन्निशम् भौमा ह्येते स्मृता स्वर्गा धर्मिणामालया मुने नैतेषु पापकर्माणो यान्ति जन्मशतैरपि भद्राश्वे भगवान् विष्णु राते हयशिराद्विजा वराह केतुमालेतो भारते कुर्मरूपधृक् मत्स्यरूपश्च गोविन्द कुरुष्वास्ते जनार्दनः विश्वरूपेण सर्वत्र सर्वत्र गोहरिः सर्वस्याधारभूतोऽसौ मैत्रेय्यास्ते खिलात्मकः यान किं पुरुषातेनि वर्षाण्यष्टो महामुने न तेषु शोको न यासो नोद्वेगाक्षुद्भयाधिकम् स्वस्था प्रजा निरातङ्का सर्वदुःख विवर्जिताः 10-12 वर्षाणां सहस्राणि स्थिरायुषः न तेषु वर्षते देवो भौमान्यं भासितेषु वै कृतत्रेताधिकं नैव तेषु स्थानेषु कल्पना सर्वेष्वेतेषु वर्षेषु सप्त कुलाचलाः नद्यश्च शतशस्तेभ्यः प्रसूता याद्विजोत्तमः इति श्रीविष्णुपुराणे द्वितीये अंशे द्वितीयोऽध्यायः अथ तृतीयोऽध्यायः भारतादि 9 खण्डों का विभाग। श्री पराशर उवाच उत्तरं यत्समुद्रस्य हिमाद्रिश्चैव दक्षिणं वर्षं तद्भारतं नाम भारते यत्र संस्ततिः नवयोजनसहस्रो विस्तारोऽस्य महामुने कर्मभूमिर्यं स्वर्गमपवर्गं च गच्छताम् महेन्द्रो मलयसय्य शुक्तिमान् ऋक्षपर्वतः विन्ध्यश्च पारयत्राश्च सप्तात्र कुलपर्वताः अतः सम्प्राप्यते स्वर्गो मुक्तिमस्मात् प्रयान्ति वै त्रयत्वं नरकं चापि यान्त्यतः पुरुषा मुने इतः स्वर्गश्च मोक्षश्च मध्यम चान्तश्च गम्यते न खल्वन्यत्र मर्त्यानां कर्मभूमो विधीयते भारतस्यास्य वर्षस्य नवभेदान्निशामयम् इन्द्रद्वीपकर्जेरुश्च ताम्रपर्णो गवस्थिमान् नागद्वीपस्तथा सौम्यो गन्धर्वस्तथवारुणः अयं तु नवमस्तेषां द्वीपः सागरसंवृतः योजनानां सहस्रं तु द्वीपोऽयं दक्षिणोत्तरात् पूर्वे किराता यस्यान्ते पश्चिमे यवना स्थिता ब्राह्मणा क्षत्रिया वैश्या मध्ये शूद्राश्च भागशः इज्जायुधवाणिज्यात् द्यैर्वर्तन्तो व्यवस्थिताः शतद्रौ चन्द्रभागाद्या हिमवत्पादनिर्गताः वेदस्मृतिमुखाद्याश्च पारयात्रोद्भवा मुने नर्मदासुरसाद्याश्च नद्यो विन्द्यात्रिनिर्गताः तापे पयोष्णे निर्विन्द्या प्रमुखा ऋक्षसम्भवाः गोदावरे भीमरथे कृष्णवेण्यादिकास्तथा सय्यापादोद्भवा नद्या स्मृता पापभयापः कृतमाला ताम्रपर्णे प्रमुखा मलयोद्भवा कृसामाचार्य कुल्याद्या महेन्द्रा प्रभवा स्मृताः ऋषिकुल्या कुमाराद्या शुक्तिमत्पादसम्भवा आसां नद्युपनद्यश्च सन्त्यन्याश्च सहस्रशः तास्त्वमे कुरु पाञ्चाला मध्यदेशादयो जनाः पूर्वदेशादिकाश्चैव कामरूपनिवासिनः पुण्ड्रा कलिङ्गा मगधा दक्षिणाद्याश्च सर्वशः तथा परान्ता सौराष्ट्रा सूराभेरास्तथार्बुदा कारुसामाल्लवाश्चैव पारयात्रानिवासिनः सौवेरासन्दबाहुणा सलवलाकोशवासिनः माद्रारामस्तथाम्बष्टा पारसेकादयस्तथा आसां पिबन्ति सलिलं वसन्ते सहिता सदा
समीपतो महाभाग हष्टपुष्टा जनाकुलाः चत्वारि भारते वर्षे युगान्यत्र महामुने कृतं त्रेता द्वापरं च कलिश्चान्यं च कच्वचित् तपस्तप्यन्ति मुनयो जुह्वते चात्र यज्विनः दानानि चात्र दीयन्ते परलोकार्थमादरात् पुरुषर्यज्ञपुरुषो जम्बुद्वीपे यदिज्यते यज्ञर्यज्ञमयो विष्णु हिरण्यद्वीपेषु चान्यथा अत्रापि भारतं श्रेष्ठं जम्बूद्वीपे महामुने यतो हि कर्म भूरेशा यतोऽन्या भोगभूमयः अत्र जन्म सहस्राणां सहस्रैरपि सत्तमा कदाचिल्लभते जन्तुर्मानुष्यं पुण्यसञ्चयात् गायन्ति देवा किल गीतकानि धन्यास्तु ते भारतभूमिभागे स्वर्गापवर्गास्पदमार्गभूते भवन्ति भूया पुरुषा सुरत्वात् कर्माण्यसङ्कल्पित तत्फलानि सन्न्यस्त विष्णु परमात्मभूते अवाप्यतां कर्म महीमनन्ते तस्मिन् लयं ये तुमला प्रयान्ते जानीमने तत्त्व वयं विलेने स्वर्गप्रदे कर्मणि देहबन्धं प्राप्स्याम धन्या खलु ते मनुष्या ये भारतेनेन्द्रियविप्रहीनाः नववर्षं तु मैत्रेय जम्बूद्वीपमिदं मया लक्षयोजनविस्तारं संक्षेपात् कथितं तव जम्बूद्वीपं समावृत्य लक्षयोजनविस्तरः मैत्रेय वलयाकार स्थिताक्षारो ददिर्बहे इति श्रीविष्णुपुराणे द्वितीये अंशे तृतीयोऽध्यायः। अथ चतुर्थोऽध्यायः। लक्ष्य तथा शाल्मल आदि द्वीपों का विशेष वर्णन। श्री पराशर उवाच क्षारोदेन यथा द्वीपो जम्बुसंज्ञोऽभिवेष्टितः संवेष्ट्याक्षारमुदतिं लक्षद्वीपस्तथा स्थितः जम्बूद्वीपस्य विस्तार शतसाहस्रसंमितः स एव द्विगुणो ब्रह्मन् लक्षद्वीप उदाहृतः सप्तमेधातिथे पुत्राप् लक्षद्वीपेश्वरस्य वै ज्येष्ठासान्तः यो नाम शिशिरस्तदनन्तरः सुखोदयस्तथा नन्दा शिवक्षेमक एव च ध्रुवश्च सप्तमस्तेषां लक्षद्वीपेश्वराहिते पूर्वं शान्तः यं वर्षं शिशिरं च सुखं तथा आनन्दं च शिवं चैव क्षेमकं ध्रुवमेव च मर्यादाकारकारस्तं तथान्ये वर्षपर्वता सप्तैव तेषां नामानि शृणुस्त्वं मुनिसत्तमः गोमेदश्चैव चन्द्रश्च नारदो दुन्दुभिस्तथा सोमकः सुमनश्चैव विभ्राजश्चैव सप्तमः वर्षाचलेषु रम्येषु वर्षेष्वेतेषु च नघा वसन्ते देवगन्धर्व सहिता सप्तं प्रजाः तेषु पुण्या जनपदाश्चिचारा च म्रियते जनः नाधयो व्याधयो वापे सर्वकालसुखं हि तत् तेषां नद्यस्तु सप्तैव वर्षाणां च समुद्रगाः नामस्तस्ता प्रवक्ष्यामि श्रुता पापं हरन्ति या अनुतप्ता शिखे चैव विपाशा त्रिदिव्यक्लमा अमृता सुकृता चैव सप्तेतास्तत्र निमग्ना एते शैलास्तथा नद्या प्रधाना कथितस्तव क्षुद्रशैलास्तथा नद्यस्तत्र सन्ते सहस्रशः तापिबन्ते सदा हृष्टा नदीर्जनपदस्तु ते अपसर्पिणी न तेषां वै न चैवोत्सर्पिणी द्विजा न त्वेवास्ते युगावस्था तेषु स्थानेषु सप्तषु त्रेतायुगसमकाला सर्वे देव महामते लक्षद्वीपादिषु ब्रह्मन् छाकद्वीपान्तकेषु वै पञ्चवर्षसहस्राणि जना जीवन्तना मया धर्मा पञ्च तथैतेषु वर्णाश्रमविभागशः वर्णाश्च तत्र चत्वार तान्निबोध वदामि ते आर्यकाकुरराश्चैव विदिस्याभाविनश्च ते विप्रक्ष वैश्यास्ते शूद्राश्च मुनिसत्तमः जम्बवृक्षप्रमाणस्तु तन्मध्ये सुमहस्तरो लक्षस्तन्नाम संज्ञोऽयं लक्षद्वीपो द्विजोत्तमः युज्यते तत्र भगवांस्ते वर्णरार्यकार्यवे सोमरूपे जगत्स्रष्टा सर्वसर्वेश्वरो हरिः लक्षद्वीपप्रमाणेन लक्षद्वीपः समावृतः तथैवेक्षुरसोदेन परिवेशानुकारिणा इत्येवं तव मैत्रेय लक्षद्वीप उदाहृतः संक्षेपेण मया भोग्या शाल्मलं मे निशामया शाल्मलस्येश्वरो वीरो वपुष्मास्तत्सु चाक्षिणो तेषां तु नाम संज्ञानि सप्तवर्षाणि तानि वै श्वेतोतो हरितश्चैव जीमूतो रोहितस्तथा वैद्यतो मानसश्चैव सुप्रभश्च महामुने शाल्मलेन समुद्रसो द्वीपेनेक्षरसोदकः विस्तारद्विगुणेनाथ सर्वथा संवृतः स्थितः तत्रापि पर्वता सप्त विज्ञेया रत्नयोनयः
वर्षाभ्यव्यञ्जका ये तु तथा सप्त च निम्नगाः कुमुदश्चोन्नतश्चैव तृतीयश्च बलाहकः द्रोणो यत्र महोषध्य स चतुर्थो महीधरः कङ्कतस्तु पञ्चमः षष्ठो महिष सप्तमस्तथा ककुद्मन् पर्वतवर सरिन्नामानि मे शृणु योनिस्थो यावतृष्णा च चन्द्रा मुक्ता विमोचने निवृते सप्तमी तासां स्मृतास्तां पापशान्तिदा श्वेतं च हरितं चैव वैद्युतं मानसं तथा जीमूतं रोहितं चैव सुप्रभं चापि शोभनं सप्तैतानि तु वर्षाणि चातुर्वर्ण्यान्युतानि वै शाल्मलयेत वर्णा च वसन्त्येते महामुने कापिलाश्चारुणपेता कृष्णाश्चैव पृथक् पृथक् ब्राह्मणा क्षत्रिया वैश्या शूद्राश्चैव यजन्ति तम् भगवन्तं समस्तस्य विष्णुर्मात्मानमव्ययम् वायभूतमकश्रेष्ठर् यज्वानो संज्ञसंगितम् देवानामत्र सान्निध्यम् मतीव सुमनोहरे शाल्मलेषु महान् वृक्षो नाम्ना निवृत्तिकारकः एष द्वीप समुद्रेण सुरोदेन समावृतः विस्ताराच्छाल्मलस्यैव स्थिमेन तु समन्ततः सुरोदक परिवृता कुशद्वीपेन सर्वतः शाल्मलस्य तु विस्तारात् द्विगुणेन समन्ततः ज्योतिषमता कुशद्वीपे सप्तपुत्रान् शृणुस्वतान् उद्भिदो वेणुमाश्चैव वैरथो लम्बनो धृतिः प्रभाकरोत कपिलस्तन्नाम्ना वर्षपद्धते तस्मिन् वसन्ति मनुजा सह दैते यदानवे तथैव देव गन्धर्व यक्ष किं पुरुषादयः वर्णास्तत्रापि चत्वारो निजानुष्ठान तत्पराः दमिना शुष्मिणा स्नेहा मन्देहाश्च महामुने ब्राह्मणा क्षत्रिया वैश्या शूद्राश्चानुक्रमोदिता यथोक्ता कर्म कर्तृत्वात् स्वाधिकारक्ष ज्ञायते तत्रैव तं कुशद्वीपे ब्रह्मरूपं जनार्दनं यजन्ता क्षपयन्त्युग्र मदिकारफलप्रदम् विद्रुमो हेमशैलश्च द्युतिमान् पुष्पवांस्तथा कुशेशयो हरिश्चैव सप्तमो मन्दराचलः वर्षाचलास्तु सप्तेते तत्र द्वीपे महामुने नद्यश्च सप्ततासां तु शृणु नामान्यनुक्रमात् धूतपापा शिवा चैव पवित्रा सम्मतिस्तथा विद्युदम्बा मही चान्या सर्वपापा हरस्त्विमाः अन्या सहस्रशस्तत्र क्षुद्रनद्यस्थलाचला कुशद्वीपे कुशस्तम्बा संज्ञया तस्य तत्स्मृतम् तत्प्रमाणेन सद्वीपो घृतोदेन समावृतः घृतोदश्च समुद्रो वै क्रौञ्चद्वीपेन संवृतः क्रौञ्चद्वीपो महाभागः श्रूयताञ्चापरो महान् कुशद्वीपस्य विस्तारात् द्विगुणो यस्य विस्तरः क्रौञ्चद्वीपे द्युतिमता पुत्रास्तस्य महात्मनः तन्नामानि च वर्षाणि तेषां चक्रे महीपतिः कुशलो मन्दगणोश्च पीवरोत्थान्तकारकः मुनिश्च दुन्दुभिश्चैव सप्तेति तत्सुता मुने तत्रापि देवगन्धर्व सेविता सुमनोहरा वर्षाचला महाबुद्धे तेषां नामानि मे शृणु क्रौञ्चश्च वामनश्चैव तृतीयश्चान्धकारकः चतुर्थो रत्नशैलश्च स्वाहिनी हयसन्निभः दिवावृत्पञ्चमश्चात्र तथान्यश्च पुण्डरीकवान् दुन्दुभिश्च महाशैलो द्विगुणास्ते परस्परम् द्वीपेषु ये शैला यथा द्वीपेषु ते तथा वर्षेष्वतेषु रम्येषु तथा शैलवरेषु च निवसन्ते निरातङ्का सह देवगणे प्रजाः पुष्करा पुष्कला धन्यास्तेस्याख्याश्च महामुने ब्राह्मणा क्षत्रिया वैश्या शूद्राश्चानुक्रमोदिता नजरमैत्रेयते तत्र या पिबन्ते क्षणुस्वता सप्तप्रधाना शतश तत्रान्या क्षुद्रनिम्नगा गौरे कुमुदवते चैव सन्ध्या रात्रिर्मनोजवा क्षान्तेश्च पुण्डरीका च सप्तेता वर्षनिम्नगा तत्रापि विष्णुर्भगवान् पुष्कराद्यर्जनार्दनः यागे रुद्रस्वरूपश्च युज्यते यज्ञसन्निधौ क्रौञ्चद्वीप समुद्रेण दधिमण्डोदकेन च आवृता सर्वतः क्रौञ्चद्वीपतुल्येन मान्यतः दधिमण्डोदकश्चापि शाकद्वीपेन संवृतः क्रौञ्चद्वीपस्य विस्तारात् द्विगुणेन महामुने शाकद्वीपेश्वरस्यापि भवस्यासु महात्मनः सप्तैवातनयास्तेषां ददो वर्षाणि सप्तशः जलदश्च कुमारश्च सुकुमारो मरीचिकः कुसुमादोश्च मोदके सप्तमश्च महाद्रुमः तत्संज्ञानैव तत्रापि सप्तवस्यानुक्रमात् तत्रापि पर्वता सप्त वर्षविच्छेदकारिणः पूर्वस्तत्रोदयगिरे जलाधारस्तथा परः तथा रैवतकः श्यामस्तथैवास्तर्गिरिद्विजः अम्बिकेयस्तथा रम्या केसरी पर्वतोत्तमः शाकस्तत्र महावृक्षः सिद्धगन्धर्वसेवितः
यत्रत्यावात संस्पर्शात् वालो जायते परः तत्र पुण्या जनपदाश्चातुर्वर्ण्या समन्विताः नद्यश्चात्र महापुण्यां सर्वपापभयापः सुकुमारे कुमारे च ललिने धेनुका च या इक्षुश्च वेणुका चैव गभस्ति सप्तमी तथा अन्याश्च शतसहस्रस्ता क्षुद्रनद्यो महामुने महीधरस्तथा शान्ति शतशोता सहस्रशः ता पिबन्ति मुदा युक्ता जलदादशु स्थिता वर्षे सुते जनपदा स्वर्गादभ्यश्च मेदिनीम् धर्मः निर्णते स्वेस्ति न संघर्ष परस्परम् मर्यादा व्युत्क्रमो नापि तेषु देशेषु सप्तसु मागाश्चामागधाश्चैव मानसा मन्दगास्तथा मगा ब्राह्मण भोजिष्ठा मागधा क्षत्रियास्तथा वैश्यास्तु मानसास्तेषां शूद्रास्तेषां तु मन्दगा शाकद्वीपे तु तैर्विष्णु सूर्यरूपो धरो मुने यथोक्तेरिज्यते सम्यक् कर्मभिर्नियतात्मभिः शाकद्वीपस्तु मैत्रेय क्षीरोदेन समावृतः शाकद्वीप प्रमाणेन वलयेनैव वेष्टितः क्षीराब्दे सर्वतो ब्रह्मन् पुष्कराख्येन वेष्टितः द्वीपेन शाकद्वीपात् द्विगुणेन समन्ततः पुष्करे सवनस्यापि महावीरो भवत्सुतः धातकेश्च तयोस्तत्र द्विवर्षेणामचिन्निते महावीरं तथैवान्यध्यातके खण्डसंज्ञितम् एकश्चात्र महाभागा प्रख्यातो वर्षपर्वतः मानसोत्तर संज्ञो वै मध्यतो वलयाकृतिः योजनानां सहस्राणि ऊर्ध्वं 50 तावदेव च विस्तीर्णं सर्वतः परिमण्डलः पुष्करद्वीपवलयं मध्यमेन विभज्यनिव स्थितो स्तोतेन विच्छिन्नं जातं तद्वर्षकद्वयम् वलयाकारमेकैकं तयो वर्षं तथा गिरेः 10 वर्षसहस्राणि तत्र जीवन्ति मानवाः निरामया विशोकाश्च रागद्वेषादिवर्जिताः अधमोत्तमो न तेष्वास्तां नवद्या वदको द्विजा निर्शासो या भयं द्वेषो दोषो लोभाधिको न च महावीरं बहिर्वर्षं धातके खण्डमन्ततः मानसोत्तरशैलस्य दैवदैत्यादिसेवितं सत्यानतेन तत्रास्तां द्वीपे पुष्करसंज्ञिते न तत्र नद्यशैला वा द्वीपे वर्षद्वयान्विते तुल्यवेशास्तु मनुजा देवास्तत्रैकरूपिणम् वर्णाश्रमाराचाहीनं धर्माचरणवर्जितं त्रैवार्ता दण्डनेते शुश्रूषारहितं च यत् वर्षद्वयं तु मैत्रेय्य भौमः स्वर्गोऽयमुत्तमः सर्वतुस्तुःखदः कालो जरारोगादिवर्जितः धातके खण्डसंज्ञश्च महावीरे च वै मुने न्यग्रोधः पुष्करद्वीपे ब्रह्मणस्थानमुत्तमम् तस्मिन् निवसते ब्रह्म पूज्यमानस्तुरासुरे स्वादोदयकेनोदिना पुष्कर परिवेष्टितः समेन पुष्करस्यैव विस्तारन् मण्डलं तथा एवं द्वीपा समुद्रैश्च सप्तभिरावृताः द्वीपश्चैव समुद्रश्च समानो द्विगुणो परो पयांसे सर्वदा सर्वसमुद्रेषु समानि वै न्यूनातिरिक्तता तेषां कदाचिन्नैव जायते स्थालिस्थमग्निसंयोगादुद्रेके सलिलं यथा तथेन्दुवृद्धो सलिलं मम्बोधो मुनिसत्तमा अनुनान्यातिरिक्ताश्च वर्धन्त्यापो रसन्ति च उदयास्तमनेष्विन्दो पक्षयो शुक्लकृष्णयोः दशोत्तराणि पञ्चैव ह्यलुङ्गानां शतानि वै अपां प्रत्यक्षयो दृष्टो सामुद्रेणां महामुने भोजनं पुष्करद्वीपे तत्र स्वयमुपस्थितं षड्रसं भुञ्जते विप्र प्रजा सर्वा सदैव हि स्वादो दुःखस्य परितो दृश्यते लोकसंस्थितिः द्विगुणा काञ्चनी भूमिः सर्वजन्तुर्विवर्जिता लोकालोकस्तदशैलो योजनायुतविस्तृतः उत्साहेणापि तावन्ते सहस्राण्यचलोहिसः ततस्तमसमावृत्य तं शैलं सर्वतः स्थितं तमश्चाण्डकटाहेन समन्तात् परिवेष्टितं 50 कोटि विस्तारा सेयमुर्वे महामुने सहे वाण्टकहाटेन स्वद्वीपाब्धिमहीधरा सेयं धात्रे विधात्रे च सर्वभूता गुणाधिका आधारभूता सर्वेषां मैत्रेय्या जगतामिति इति श्रीविष्णुपुराणे द्वितीये अंशे चतुर्थोऽध्यायः अथ पंचमोऽध्यायः 7 पाताल लोकों का वर्णन। श्री पराशर उवाच विस्तार एष कथित पृथिव्या भवतो मया 70 सहस्राणि द्विजोच्छ्रायोऽपि कथ्यते 10,000 पातालं मुनिसत्तमा अतलं वितलं चैव नितलं च गभस्तिमत् महाख्यं सुतलं चाग्रं पातालं चापि सप्तमम्
शुक्ल कृष्णारुणापेता शर्करा शैल कांचनाः भूमयो यत्र मैत्रेय वर प्रसाद मंडिताः तेषु दानव दैतेया यक्षाश्च शतशस्तथा निवसन्ते महानागा जातयश्च महामुने स्वर्लोकादपि रम्याणि पातालानीति नारदः प्राह स्वर्गा सदा मध्ये पातालाभ्यागतो दिवे आह्लादकारिण शुभ्राह्मणयो यत्र सुप्रभा नागाभरणभूषासु पातालं केन तत्स्ममम् दैत्यदानव कन्याभिरतिश्चेतश्च शोभिते पाताले कस्य न प्रेतिर्विमुक्तस्यापि जायते दिवार्करश्मयो यत्र प्रभं तन्वन्ति नातपम् शशिरश्मिर्न शीताय निशिद्योत्राय केवलम् भक्ष्यभोज्य महापान मुदितैरपि योगिभिः यत्र न ज्ञायते कालो गतोऽपि धनुजादपे वनानि नद्यो रम्याणि सरांसि कमलाकरा पुष्कोकिला बिलापश्च मनोज्ञाम्बरणानि च भूषणान्यत शुभ्राणि गन्धाढ्यं चानुलेपनम् वीणा वेणुमृदङ्गानां स्वनास्तूर्याणि च द्विजा एतान्यानि चोदार भाग्यभोगानि दानवे दैत्यो रगैश्च भुज्यन्ते पातालान्तरगोचरे पातालानमदयश्चास्ते विष्णुर्यातामसि तनुः शेषाख्या यद्गुणद्वक्तुं न शक्ता दैत्यदानवाः योऽनन्ता पठ्यते सिद्धिर्देवो देवर्षि पूजितः स सहस्रशिरा व्यक्त स्वस्तिकामलभूषणः फणामणिसहस्रेण य स विद्योतयन् दिशः सर्वान् करोति निर्वेयान् हिताय जगतो सुरान् मदा घूर्णितनेत्रस्थो य सदैवैककुण्डलः किरीटे सग्धरो भाते साग्ने श्वेत इवाचलः नीलवासा मधुस्तिक्त श्वेतहारोपशोभितः साभ्रगङ्गा प्रवाहोऽसौ कैलासाद्रिरिवापरः लाङ्गलासक्तहस्ताग्रो बिभ्रन् मुसलमुत्तमम् उपास्यते स्वयं कान्त्या यो वारुण्या च मूर्तया कल्पान्ते यस्य वक्त्रेभ्यो विशानलशिखोज्ज्वलः सङ्कर्षणात्मको रुद्रो निष्क्राम्यान्ति जगत्त्रयम् स बिभ्रच्छेखरे भूतमशेषक्षितिमण्डलम् आस्ते पातालमूलस्थ शेषो शेषसुरार्जितः तस्य वीर्यं प्रभावश्च स्वरूपं रूपमेव च न हि वर्णयितुं शक्यं ज्ञातुं च धृतशैरपि यस्यैषा सकला पृथिवी फणामणिशिखारुणा आस्ते कुसुममालेव कस्तद्वीर्णं वसिष्यति यदा विजृम्भतेऽनन्तो मदा घूर्णितलोचनः तदा चलति भूरेशा साधितो यासकानना गन्धर्वाप्सरसा सिद्धा किन्नरो रगचारिणा नान्तगुणानां गच्छन्ते तेनानन्तो यमव्ययः यस्य नागवधू हस्तर्लेपितं हरिचन्दनं मुहुश्वासनिलापास्तं याति दिक्षोदवासताम् यमाराध्य पुराणर्षे गोर्गो ज्योतिंशिवत्वतः ज्ञातवान् सकलं चैव निमित्ता पठितं फलम् तेने यनागवर्येण शिरसा विधृतामहि बिभर्तिमालां लोकानां सदैवासुरमानुषाम् इति श्रीविष्णुपुराणे द्वितीये अंशे पंचमोऽध्यायः। अथ षष्ठीतमोऽध्यायः। भिन्न भिन्न नरकों का तथा भगवन् नाम के महात्म्य का वर्णन। श्री पराशर उवाच ततश्च नारका विप्र भुवोध सलिलस्य च पापिनो येषु पात्यन्ते तच्छृणुस्व महामुने रौरवसोकरो रोधस्थालो विशनसस्तथा महाज्वालस्तप्तकुम्भो लवणोऽथ विलोहितः रुद्राम्बो वैतरणे कृमिशा कृमिभोजनः असिपत्रवनं कृष्णो डलाभक्षश्च दारुणः तथा पूयवः पापो वन्यज्वालो यदशिरा सन्दशाकालसूत्रश्च तमश्चावेचिरेव च स्वभोजनोऽथा प्रतिष्ठाश्च प्रचिच्च च तथा परः इत्येवमादयश्चान्ये नरकाभिषदारुणाः यमस्य विषये घोरा शस्त्राग्ने भयतागिनः पतन्ति येषु पुरुषा पापकर्म रतास्तुते कूटसाक्षी तथा सम्यक् पक्षपाते न यो वदेत् यश्चान्यद्दण्डतं वक्ते स नारो याति रौरवम् भ्रूणः पुरहन्ता च गोग्नश्च मुनिसत्तमा यान्ति ते नरकं रोधं यच्चोच्छ्वासनिरोधकः सुरापो ब्रह्मः हर्ता सुवर्णस्ति च सूकरे प्रयान्ते नरके यश्च ते संसर्गमुपेति वै राजन्यवैश्यः ताले तथैव गुरुतल्पगः तप्तकुण्डेषु सृग्गामे हन्ति राजभटश्च यः साध्वे विक्रयकृद्वन्द्व बालके सरविक्रये तप्तलोहे पतन्त्येते यश्च भक्तं परित्यजेत् स्नुषां सुतां चापि गत्वा महाज्वाले निपात्यते अवमन्ता कुरुणां यश्च क्रोष्टा नराधमः वेददोषयिता यश्च वेदविक्रयिकश्च यः अगम्यगामि यश्च स्यात्ते यान्ति लवणं द्विजा चोरो विलोह पतते मर्यादा दोषकस्तथा
देवद्वज पितृद्वेष्टा रत्नदोषहिता च यः स याते कृमिभक्षे वै कृमिसे च दुरिष्टकृत् पितृदेवातिथिस्त्यक्त्वा पर्यन्नासे नराद्धमः लाला भक्षेत यात्रुग्रे शरकर्ता च वेदके करोति कर्णिनो यश्च खड्गादिकृन्नरः प्रयान्त्येते विशनसे नरके वृषदारुणे असत्प्रेतिगृहीता तु नरके यात्यधो मुखे अयाज्य याजकश्चैव तथा नक्षत्रसूचकः वेगे पूयवहे चैको यातिमिष्टान्नपुङ्नरः लाक्षामांसरसानां च तिलानां लवणस्य च विक्रेता ब्रह्मणो जाते तमेव नरकं द्विजा मार्जारकुक्कुटक्षागस्वराराहङ्गमान् पोषयन्नरकं याते तमेव द्विजसत्तम रङ्गोपजीविकैर्वर्त कुण्डाशे गर्दस्तथा शोचे माहिषगस्तैव पर्वगाकार्यो द्विजः आगरादाहि मित्रघ्न शाकुनिघ्न यजाजकः रुद्रान्ते पतन्त्ये मे सोमं विक्रीणते च ये मखः ग्रामहन्ता च याति वैतरणिं नरः रेतः पातातिकर्तारो मर्यादाभेदिनो हि ये ते कृष्णे यान्ति शौचाश्च कुहका जीविनश्च ये असि पत्रवनं याति वनछेदि वृथैव यः और भृको मृगव्याधो वह्निज्वाले पतन्ते वै यान्त्येते द्विज तत्रैव ये चापाकेषु वह्निदा व्रतानां लोपको यश्च स्वश्रमाब्धिश्चतुश्चयः सन्दशयात्मना मध्ये पततस्तावुभावपे दिवा स्वप्ने च स्कन्दन्ते ये नरा ब्रह्मचारिणः पुत्रैरभ्यापिता ये च ते पतन्ति स्वभोजने एते चान्ये च नरका शतशोथा सहस्रशः येषु दुष्कृतकर्माणि पच्यन्ते यातना गता तथैव पापन्येतानि तथान्यानि सहस्रशः भुञ्जन्ते तानि पुरुषैर्नरकान्तरगोचरे वर्णाश्रमविरुद्धं च कर्म कुर्वन्ति ये नरा कर्मणा मनसा वाचा निरयेषु पतन्ति ते अधशिरोभिर्दृश्यन्ते नारकीर्दिविदेवता देवाश्चादो मुखान् सर्वान् नदा पश्यन्ति नारकान् स्थावर कृमयोग्याश्च पक्षिणा पशवो नरा धार्मिकास्त्रदशास्तद्वन् मोक्षेण यथाक्रमम् सहस्रभाग प्रथमा द्वितीयानुक्रमास्तथा सर्वे ये ते महाभागा यावन् मुक्तिसमाश्रया यावन्तो जन्तवः स्वर्गे तावन्तो नरकोकसः पापकृत्याति नरकं प्रायश्चित्तपराङ्मुखः पापानामनुरूपाणि प्रायश्चित्तानि यद्यथा तथा तथैव संस्मृत्य प्रोक्तानि परमर्षिभिः पापे गुरुणि स्वल्पान्ये च तद्विदः प्रायश्चित्तानि मैत्रेय जगुस्वायम्भुवादयः प्रायश्चित्यानि शोषाणि तपकर्मात्मकानि वै यानि तेषामशेषाणां कृष्णानुस्मरणं परम् तते पापेन तापो वै पुंसः प्रजायते प्रायश्चित्तं तस्येकं हरिसंस्मरणं परम् प्रातर्निष्ठा सन्ध्या मध्याह्नादिश संस्मरन् नारायणमवाप्नोते सद्य पापक्षयान्नरः विष्णुसंस्मरणाक्षेण समस्तक्लेशसञ्जयः मुक्तिं प्रयाति स्वर्गाप्तिस्तस्य विघ्नो नुमीयते वासुदेवो मनो यस्य जपहोमार्चनादिषु तस्यान्तरायु मैत्रेय देवेन्द्रत्वादितं फलम् क्व नाकपृष्ठगमनं पुनरावृत्तिलक्षणं क्व जपो वासुदेवेते मुक्तिबीजमनुत्तमम् तस्मात् हर्निशं विष्णुं संस्मरत्य पुरुषमुने नयाति नरकं मर्त्य संक्षीणाखिलपातकः मनः प्रीतिकरं स्वर्गो नरकस्तद्विपर्ययः नरकस्वर्गसंज्ञेवे पापपुण्ये द्विजोत्तमः वस्तुवेकदुःखाय सुखायश्चाय गमाय च कोपाय च तस्तस्मात् वस्तुं वस्त्वात्मकं कुतः तदेव प्रीतये भूत्वा पुनर्दुःखाय जायते तदेव कोपाय यतः प्रसादाय च जायते तस्मात् दुःखात्मकं नास्ति न च किञ्चित् सुखात्मकं मनसः परिणामोऽयं सुखदुःखादिलक्षणः ज्ञानमेव परं ब्रह्म ज्ञानं बन्धाय चिष्यते ज्ञानात्मकमिदं विश्वं न ज्ञानाद् विद्यते परं विद्या विद्येति मैत्रेय ज्ञानमेवोपधारय एवमेतन्मया ख्यातं भवतो मण्डलं भुवः पातालानि च सर्वाणि तथैव नरकाद्विजः समुद्रा पर्वताश्चैव द्वीपा वर्षाणि निम्नगाः संक्षोपार्थ सर्वमाख्यातं किं भूया श्रोतुमिच्छसि इति श्रीविष्णुपुराणे द्वितीये अंशे षष्ठोऽध्यायः अथ सप्तमोऽध्यायः भूर्भुव आदि 7 ऊर्ध्वलोकों का वृतांत। श्री मैत्रेय उवाच कथितं भूतलं ब्रह्मन् ममेतदखिलं त्वया भूर्लोकादिकान् लोकान् श्रोतुमिच्छाम्यहं मुने तथैव ग्रहसंस्थानं प्रमाणानि यथा तथा समाचक्ष्व महाभागा तन्मह्यं परिपृच्छते। श्रीपराशर उवाच रविचन्द्रमसूर्यामन् मयूखैरवभास्यते
स समुद्रस्तरिच्छैला तावते पृथिवी स्मृता यावत् प्रमाण पृथिवी विस्तार परिमण्डलात् नभस्तावत् प्रमाणं वै व्यासमण्डलतो द्विजा भूमिर्योजन लक्ष्येतु सौरं मैत्रेय मण्डलं लक्षादिवाकरस्यापि मण्डलं शशिनः स्थितं पूर्णे शतसहस्रे तु योजनानां निशाकरात् नक्षत्रमण्डलं कृष्णामुपरिष्टात् प्रकाश्यते 2 लक्षे चोत्तरे ब्रह्मन् बुधो नक्षत्रमण्डलात् तावत् प्रमाणभागे तु बुधस्याप्युशना स्थितः अंगकारोऽपि शुक्रस्य तत्प्रमाणे व्यवस्थितः लक्षद्वये तु भौमस्य स्तो देव पुरोहितः शौरे बृहस्पतेक्षोर्ध्वं 2 लक्षे समवस्थितः सप्तर्षि मण्डलं तस्मात् लक्षमेकं द्विजोत्तमः ऋषिभ्यस्तु सहस्राणां शतादूर्ध्वं व्यवस्थितः मेढे भूता समस्तस्य ज्योतिश्चक्रस्य वै ध्रुवः लोक्यमेतत् कथिं मुत्सदेदन् महामुने इज्जाफलस्य भूरेसा इज्जाचात्रा प्रतिष्ठिता ध्रुवादूर्ध्वं महर्लोके यत्र ते कल्पवासिनः एकयोजनकोटिस्तु यत्र ते कल्पवासिनः 2 कोटिजनो लोके यत्र ते ब्रह्मणस्तुता सनन्दनाद्या प्रतिता मैत्रेय्यामचलचेतसः चतुर्गुणोत्तरे चोर्ध्वं जनलोकास्तपस्थितं वैराजा यत्र ते देवा स्थितादाः विवर्जिता षड्गुणेन तपोलोकास्थित्यलोको विराजते अपनुर्मार्गा यत्र ब्रह्मलोको हि सस्मृतः पदागम्यन्तु यत्किञ्चिद्वस्ते पृथिवीमयं स भूर्लोकः समाख्यातो विस्तरो यस्मयोदितः भूमिसूर्यान्तरं यच्च सिद्धादिमुनिसेवितं भुवर्लोकस्तु सोऽप्युक्तो द्वितीयो मुनिसत्तमः दुर्वास्तूर्यान्तरं यच्च नियुक्तानि 14 स्वरलोकं सोऽपि गयितो लोकसंस्थानचिन्तके त्रैलोक्यमेतत्कृतकं मैत्रेय्य परिपठ्यते जनस्तपस्तथा सत्यमिति चाकृतं त्रयम् कृतकाकर्तयोर्मध्ये महर्लोकम् इति स्मृतः शून्यो भवति कल्पान्ते योऽन्त्यस्तव विनश्यति एते सप्तमया लोका मैत्रेय्य कथितस्तव पातालानि च सप्तैव ब्रह्माण्डे सविस्तरः एतदण्डकटाहेन तिर्यकचोर्ध्वमदस्तदा कपित्त यथा बीजं सर्वतो वै समावृतं दशोत्तरेण पयसा मैत्रेय्याण्डं च तद्वतं सर्वं भूपरिधानोऽसो वह्निनां वेष्टितो बहिः वह्निश्च वायुना वायुर्मैत्रेय्य नभसावृतः भूतादिना नभसोऽपि महता परिवेष्टितः दशोत्तराण्यशेषाणि मैत्रेय्यानि सप्तवै महान्तं च समावृत्य प्रधानं समवस्थितम् अनन्तस्य तदन्त्यान्तं संख्यानं चापि विद्यते तदन्तनन्तमसंख्यातं प्रमाणं चापि वै यतः हेतुभूतमशेषस्य प्रकृते सा परामुने अण्डानां तु सहस्राणां सहस्राण्ययुतानि च ईदृशानां तथा तत्र कोटिकोटिशतानि च दारुण्यग्निर्यथा तैलं तिले तद्वन्पमानपे प्रधानैव स्थिते व्यापे चेतनामात्मवेदनः प्रधानं चापमाश्चैव सर्वभूतात्मभूतया विष्णुशक्त्या महाबुद्धे वृतो संश्रयधर्मिणो तयो सेवा पृथग्भाव कारणं संश्रयं च या क्षोभकारणभूता च सर्गकाले महामते यथा सक्तं जले पातो बिभर्ते कणिकाशतं शक्ते सापि सदा विष्णु प्रधान पुरुषात्मकं यथा च पादपमूलस्कन्धशाखादिसंयुतः आदिबीजात् प्रभवते बीजानन्यानि वै ततः प्रभवन्ते तदस्तेभ्यः सम्भवन्त्या परे द्रुमां तेऽपि तल्लक्षणद्रव्या कारणानुगता मुने एवमव्याप्यता पूर्वं जायन्ते महदादयः विशेषान्तस्ततस्तेभ्यः सम्भवन्त्या सुरादयः तेभ्यश्च पुत्रास्तेषां पुराणामपरिसुता बीजाद्विक्ष प्रभुरेण यथा ज्ञापय च स्तरो भूतानां भूतसर्गेण नैवास्त्यापचयस्तथा सन्निधानाद्यथाकाश कालाद्या कारणं तत्र तथैव परिमाणेन विश्वस्य भगवन् हरिः व्रेहि बीजे यथा मूलं नालं पुत्राङ्कुरो तथा काण्डं कोशस्तु पुष्पं च क्षीरं तदवच्च तण्डुला तुषाकणश्च सन्तो वैघ्यान्त्या विर्भवात्मान् प्ररोरहेतु सामग्र मे समाद्या मुनिसत्तमा तथा कर्मस्वनेकेषु देवाद्या समवस्थिता विष्णुशक्तिं समंसाद्या प्ररोहमुपयन्ति वे सा च विष्णु परं ब्रह्म यथा सर्वमिदं जगत् जगच्च यो यत्र चेदं यस्मिश्च लयमिष्यति तद् ब्रह्म तत्परं धाम सत्परमं पदं यस्य सर्वमवद्भेन यतश्चेदच्चराचरं स एव मूलप्रकृते व्यक्तरूपे जगच्च सः तस्मिन्नेव लयं सर्वं याति तत्र च तिष्ठति कर्ता क्रियाणां स च इज्जते क्रतो स एव तत्कर्मफलं च तस्य सृगादि यत्साधनमप्यशेषं हरेर्न किञ्चित् व्यतिरिक्तमस्ति इति श्रीविष्णुपुराणे द्वितीये अंशे सप्तमोऽध्यायः अथ अष्टमोऽध्यायः सूर्य नक्षत्र एवं राशियों की व्यवस्था तथा कालचक्र लोकपाल और गंगा विर्भाव का वर्णन। श्री पराशर उवाच व्याख्यातमे तद ब्रह्मांड संस्थानं तव सुब्रता तथा प्रमाण संस्थाने सूर्यादीनां शृणुस्व मे योजनानां सहस्राणि भास्करस्य रथो नव एषा दण्डस्तथैवास्य द्विगुणो मुनिसत्तमा सार्धकोटिस्तथा सप्त नियुन्त्यानि दिकानि वै
योजनानां तस्याक्ष तत्र चक्रं प्रतिष्ठितं त्रिनाभेमवते पंचारे षण्णेमिन्यच्छात्मके संवत्सरमये कृष्णं कालचक्रं प्रतिष्ठितं हयाश्च सप्त छन्दांसि तेषां नामानिमेषणो गायत्री च बृहत्युष्णी जगति त्रिष्टुमेव च अनुष्टुपङ्क्तिरित्युक्ता छन्दांसि हरयो रवे चत्वारिंशत् सहस्राणि द्वितीयोक्षो विवस्वतः पञ्चान्यानि तु साध्यानि स्यन्दनस्य महामते अक्षप्रमाणमुभयो प्रमाणं तद्युगार्धयो ह्रस्वोक्षत्रस्द्वावर्त ध्रुवाधारो रथस्य वै द्वितीये क्षेत्र तच्चक्रं स्थितं मानसमाचले मानसोत्तरशैलस्य पुरवतो वास्तवीपुरी दक्षिणे तु यमस्यान्ता पते चाम्बरुणस्य च उत्तरेण च सोमस्य तासां नामानिमेषणो वस्वोकसारा शक्रस्य याम्या संयमिनी तथा पुरे सुखाजलेशस्य सोमस्य च विभावरे काष्ठागतो दक्षिणता क्षिप्ते शूर्वसर्पते मैत्रय्या भगवान् भानुर्ज्योतिषां चक्रसंयुतः अहोरात्र व्यवस्थान कारणं भगवत्नवे देवयान परपन्था योगिनां क्लेशसंक्षये दिवसस्य रविर्मध्ये सर्वकालं व्यवस्थितः सर्वद्वीपेषु मैत्रेय्या निषार्धस्य च सम्मुखः उदयास्तमने चैव सर्वकालं तु सम्मुखे विदिशासु तुदेशासु तथा ब्रह्मणदिशासु च यर्यत्र दृश्यते भास्वन् सा तेषामुदय स्मृता तिरोभावं च यत्रेति तत्रैवास्तमनं रवे नैवास्तमनमर्कस्य नोदया सर्वदा सतः उदयस्तमनाख्यं हि दर्शनादर्शनं रवे चक्रादीनां पुरे तिष्ठन् सत्येष पुरत्रयं विकोणो द्वा विकोणस्थस्त्रीनकोणाद्विपुरे तथा उयतो वर्धमानाभिरामध्यान्नत्तवत्नवे तथा परं रसन्तेभिर्गोभिस्तं नियच्छते उदयास्तमनाभ्यां च स्मृते पूर्वादिशो दिशो यावत् पुरस्तात्पत्ते तावत् पृष्ठे च पार्श्वयो ऋते मरग्रे मेरोरुपरि ब्रह्मणसभां ये ये मरीचयोर्गस्य प्रयान्ति ब्रह्मणसभां ते ते निरतास्तदभासा प्रदीपमुपयन्ति वे तस्माद्दिश्यत्तरस्यां वै दिवारात्रि सदैव हि सर्वेषां दीपवर्षाणां मेरुरुतरतो यतः प्रभाविवस्ततो रात्रावस्थं गच्छति भास्करे विशत्यग्निमतो रात्रौ वह्निर्दूरात् प्रकाशते वह्ने प्रभा तथा भानुर्दिनेष्वा विशति द्विजः अतीव वह्निसंयोगात् दत्तः सूर्यः प्रकाशते तेजसे भास्कराग्नेये प्रकाशोष्णस्वरूपिणी परस्परानुप्रवेशादाप्येते दिवानिशं दक्षिणोत्तरभूम्यर्धे समुत्तिष्ठति भास्करे अहोरात्रं विशन्त्यम्ब तमप्राकाशशीलवत् अताम्राहे भवन्त्यापो दिवानक्ता प्रवेशनात् दिनं विशति जयपाम्बो भास्करेस्तु द्वैपसि तस्मात् शुक्ला भवन्त्यापो नक्तमन्न प्रवेशनात् एवं पुष्करमध्ये न यदा याते दिवाकरः त्रिंशत् भानुमेदिन्यास्तदा मुहूर्तकी गतिः कुलाल चक्र पर्यंत भ्रमन्नेशा दिवाकरः करोत्यहतस्तदा रात्रिमुञ्चमेदिनीं द्विजा अयनस्तोस्तरस्याद मकरं याति भास्करः तथा कुम्भं च मीनं च राशे राश्यनतरं द्विजः प्रसेव्येतन्मुक्तेषु ततो वैष्णुवतीं गतिं प्रयाते सविता कुर्वन्नहोरात्रं ततस्तमं ततो रात्रिक्षयं याति वर्धतेनु दिनं दिनं ततश्चामितनस्यान्ते परां काष्ठामुपागतः राशिं कर्कटं प्राप्य कुरुते दक्षिणायनं कुलालचक्रपर्यन्तो यथा शीघ्रं प्रवर्तते दक्षिण प्रक्रमे सूर्यस्तथा शीघ्रं प्रवर्तते अतिवेगतया कालं वायुवेगबलाच्चरन् तस्मात् प्रकृष्टां भूमिं तु कालेनाल्पे न गच्छति सूर्यद्वादशभिषोग्रान् मुहूर्ते दक्षिणायने त्रयोदशार्धमक्षाणां मन्नातो चरति द्विजा मुहूर्तैस्तावद्रेक्षाणि नक्तमष्टादशश्चरन् कुलालचक्रमध्यस्थो यथा मन्दं प्रसर्पते तथो गयेन सूर्यः सर्पते मन्दविक्रमः तस्मात् दीर्घेण कालेन भूमिमल्पातु गच्छते अष्टादश मुहूर्तं यत् तदुत्तरणाय पश्चिमम् अहर्भवति तच्चापि चरते मन्दविक्रमः त्रयोदशार्धमन्नातो वृक्षाणां चरतैरपि मुहूर्तैस्तावद्वृक्षाणि रात्रौ द्वादशभिश्चरन् अतो मन्दतरं नाभ्या चक्रं भ्रमति वै यथा मृत्पिण्ड इव मध्यस्थो ध्रुवो भ्रामति वै तथा कुलालचक्रणाभिस्थो यथा तत्रैव वर्तते ध्रुवस्तथा हि मैत्रेय तत्रैव परिवर्तते उभयो काष्ठयोर्मध्ये भ्रमतो मण्डलानितो दिवानक्तं च सूर्यस्य मन्दा शीघ्रा च वै गतिः मन्दाने यस्मिन्नयने शीघ्रा नक्तं तदा गतिः शीघ्रा निशि यदा चास्य तदा मन्दा दिवा गतिः एकप्रमाणमेवैषा मार्गं याते दिवाकरः अहोरात्रेण यो भुङ्क्ते समस्ता राशयो द्विजः षडेव राशिन यो भुङ्क्ते रात्रावान्या च षड्दिवा राशिप्रमाणजनिता दीर्घरस्वात्मकं दिने तथा निशायां राशीनां प्रमाणैर्लघुदीर्घता दिनादिदीर्घरस्वत्वं तद्भोगेनैव जायते उत्तरे प्रक्रमे शीघ्रा निशिमन्दा गतिर्दिवा दक्षिणे त्वयने चैव विपरीता विवस्वतः उषा रात्रे समाख्याताभ्युष्टिश्चाप्युच्यते दिनं प्रोच्यते च तथा सन्ध्या उषाभिष्टोत्तरन्तरं सन्ध्याकाले च सम्प्राप्ते रौद्रे परमदारुणे
मन्देह राक्षसा घोरा सूर्यमिच्छन्ति खादितुम् प्रजापते कृता शापस्तेषां मैत्रेय राक्षसाम् अक्षयत्वं शरीराणां मरणं च दिने दिने तथा सूर्यस्तैर्युद्धं भवत्यन्त्यन्तदारुणम् ततो द्विजोत्तमस्तोग्यं संक्षिम्पन्ति महामुने ओंकार ब्रह्म संयुक्तं गायत्रा चाभिमन्त्रितं तेन दह्यन्ति ते पाप व्रजे भूतेन वारिणा अग्निहोत्रे हूयते या समन्त्रा प्रथमा हुतिः सूर्य ज्योति सहस्रांशस्तया दीप्यति भास्करः ओंकारो भगवान् विष्णुस्त्रिधामा वचसां पतिः तदुच्चारण तदस्ते तो विनाशं यान्ति राक्षसा वैष्णवंश परः सूर्यो योन्ता ज्योतिरसंप्लवम् अभिधायक ओंकारस्तस्य तत्प्रेरकः परः तेन सम्प्रेरितं ज्योतिरोंकारेण दीप्तिमत् दहत्याशेष रक्षांसि मन्देहाख्यन्यघान्निवै तस्मान्नोल्लङ्घनं कार्यं सन्ध्योपासनकर्मणः सहन्ते सूर्यसन्ध्यायां नोपास्तिं कुरुते तु यः तथा प्रयाति भगवान् ब्राह्मणैरभिरक्षितः बालखिल्याभिदिश्चैव जगता पालनोद्यतः काष्ठान्निमेषा दश पञ्च चैव त्रिशञ्च काष्ठा गणयेत्कलाञ्च त्रिशत्कलश्चैव भवेन मुहूर्तं तैत्रिंशतारात्र्यहनि समेते रासवृद्धिं तु हर्भागे दिवसानां यथाक्रमम् संध्या मुहूर्तमात्रा वे रासवृद्ध्यो समस्मृता रेखा प्रवृत्तिथादित्ये त्रिमुहूर्तज्ञते रवो प्रातः संस्मृत्य कालो भागश्चान्नः च पञ्चमः तस्मात् प्राप्तस्तु तत्कालं त्रिमुहूर्तस्तु सङ्गवः मध्याह्नस्त्रिमुहूर्तस्तु तस्मात् कालास्तु सङ्गवात् तस्मान् मध्याह्नकालात् कालदापर्ण इति स्मृतः त्रय एव मुहूर्तास्तु कालभागस्मृतो बुधे अपराह्णे व्यतीते तु कालसायाह्न एव च दश पञ्च मुहूर्ता वै मुहूर्तास्त्रय एव च दश पञ्च मुहूर्तं वै अवर्वै शुभचं स्मृतं वर्धते रसते चैवाप्ययने दक्षिणोत्तरे अहस्तो गसते रात्रिं रात्रिर्गसति वासरं शरद्वन्दसतो मध्ये विशुभं च विभाव्यते तुलामेषकते भानो समरात्रे दिनं तु तत् कर्कटावस्थिते भानो दक्षिणायनमुच्यते उत्तरायणमप्युक्तं मकरस्थे दिवाकरे त्रिंचन मुहूर्तं कथितम् अहोरात्रं तु यन्मया तानि 50 ब्रह्मन् पक्ष इत्यभिधीयते मासा पक्षद्वयोर्नोक्तो द्वमासोचार्कजावृतुः ऋतोत्रयं चाप्ययनं द्वेयिने वर्षसंज्ञिते संवत्सरादय 5 चतुर्मासा विकल्पिता निश्चया सर्वकाल्यस्य युगमित्यभिधीयते संवत्सरस्तु प्रथमो द्वितीयः परिवत्सरः इद्वत्सरतदेयस्तु चतुर्थश्चानुवत्सरः वत्सरा पञ्चमश्चात्र कालोऽयं युगसंज्ञितः यश्वेतस्योत्तरशैल शृङ्गवानिति विश्रुतः त्रीणि तस्ततु शृङ्गाणि येरयं शृङ्गवान् स्मृतः दक्षिणं चोत्तरं चैव मध्यमं वैश्वं तथा शरद्वन्द्वसन्ततोर्मध्ये तदभानु प्रतिपद्यते मेषादौ च तुलादौ च मैत्रेय विषवस्थितः तदा तुल्यमहोरात्रं करोतीति मिरापः दश पञ्च मुहूर्तं वै तदेतद्वयं स्मृतं प्रथमे कृतिका भागे यदा भास्वान् तदा शशे विशाखानां चतुर्थेंशे मुने तिष्ठन्ति संशयं विशाखानां यदा सूर्यश्चरन् स तृतीयकं तदा चन्द्रं विचारणीयात् कृत्तिकाशिरसि स्थितं तदेव विशुभाख्योऽयं कालः पुण्यो विधीयते तदा दानानि देयानि देवेभ्यः प्रयतात्मभिः ब्रह्मणेभ्यः पितृभ्यश्च मुखमेतत्तु दानजम् दत्तदानस्तु विषवे कृतकृत्योऽभिजायते अहोरात्रार्धमासात्तु कालाकाष्ठाक्षणस्थिता पूर्णमासे तथा ज्ञेया अमावस्या तथैव च शनिवाले कुहुश्चैव राका चानुमतिस्तथा तपस्तपस्यो मधुमाधवो च शुक्रशुचिश्च नयमुत्तरं स्यात् नभो नभस्यो च इषस्तथुर्जा सहस्याविति दक्षिणं तत् लोकालोकश्च यशैला प्रगुप्ते भवतो मया लोकपालास्तु चत्वारस्तत्र तिष्ठन्ति सुव्रता सुधामा शङ्खपाञ्चैव कर्दमस्यात्मतो द्विजा हिरण्यरोमा चैवान्यश्चतुर्था केतुमानपे निर्द्वन्द्वा निरभिमाना निरस्तन्द्रा निष्प्रग्रह लोकपालास्तथा ह्येते लोकालोकचतुर्दिशम् उत्तरं यदगस्तस्य अजवीथ्यात् दक्षिणम् पितृयान् स वैपन्था वैश्वानरपथाद्वहि तत्रासते महात्माना ऋषयो योग्निहोत्रिणः भूतारम्भ कृतं ब्रह्म संसन्तो त्रिगुणात्मजा प्रारम्भे तु ये लोकास्तेषां पन्थास दक्षिणः चलितं ये पुनर्ब्रह्म स्थापयन्ते युगे युगे सन्तत्या तपसा चैव मर्यादा विसुतेन च जायमानास्तु पूर्वे च पश्चिमानां गृहेषु वै पश्चिमाश्चैव पूर्वेषां जायन्ते निधनेष्विह एवमावर्तमानस्ते तिष्ठन्ते नियतव्रता सवितुर्दक्षिणं मार्गं धृताया चन्द्रतारकं नागवेद्योच्चरं यच्च सप्तर्षविश्च दक्षिणम् उत्तरा सवितो पन्था देवयानश्च सस्मृतः तत्र ते वशिनः सिद्धा विमला ब्रह्मचारिणः सन्तते ये जुगुप्सन्ते तस्मान् मृत्युश्जितश्च ते
अष्टाशीति सहस्राणि मुनीनामुर्ध्वरेतसाम् उदक्वन्तानमर्यम्णा स्थितान्या भूतसम्प्लवम् ते सम्प्रयोगा लोभस्य मैथुनस्य च वर्जनात् इच्छाद्वेषात् प्रवृत्त्या च भूतारम्भविवर्जनात् पुनश्च कर्मसंयोगात् शब्दादोषदर्शनात् इत्येवे कारणे शुद्धास्ते मृतत्वं हि भेषजे आभूतं सम्प्लवं स्थानम् अमृतं विभाव्यते त्रैलोक्यस्थितिकालोऽयम् उपमारम् उच्यते ब्रह्महत्याश्वमेधाभ्यां पापपुण्यकृतो विधे आभूता सम्प्लवा तन्तो फलमुक्तं तयोर्द्विजा यावनमात्रे प्रदेशे तु मैत्रेय्यावस्थितो ध्रुवा क्षयमायाति तावत्तु भूमेराभूतसम्प्लवात् ऊर्ध्वोत्तरमृषेभ्यस्तु ध्रुवो यत्र व्यवस्थितः एतद् विष्णुपदं दिव्यं तृतीयं योम्निभास्वरं निर्धूतदोषपङ्कानां यतीनां संयतात्मनां स्थानं तत्परं विप्र पुण्यपापरिक्षये अपुण्यपुण्यो परमे क्षीणाशेषाति हेतवः यत्र गत्वा न शोचन्ते तद् विष्णो परमं पदम् धर्मध्रुवाद्यात् तिष्ठन्ते यत्र ते लोकसाक्षिणः तस्साष्टोपन्नगो योगात् तद् विष्णो परमं पदम् यत्रोत्तमे तत्प्रोक्तं यद्भूतं स चराचरम् भाव्यं च विश्वं मैत्रेय तद् विष्णो परमं पदम् दिवे वा चक्षुराततं योगिनां तन्मयात्मनां विवेकज्ञानदृष्टं च तद् विष्णो परमं पदम् यस्मिन् प्रतिष्ठितो भास्वन् मेढीभूता स्वयं ध्रुवः ध्रुवे च सर्वज्योतिंसि ज्योतिष्वम्भो मुचो द्विजा मेघेषु संगता वृष्टिर्वृष्टे सृष्टे च पोषणम् अप्यायनं च सर्वेषां देवादीनां महामुने ततश्चाजाहुते द्वारा पोषितास्ते हविर्भुजः वृष्टे कारणतां यान्ते भूतानां स्थितये पुनः एवमेतत् पदं विष्णुस्तृतीयामलमात्मकम् आधारभूतं लोकानां त्रयाणां वृष्टिकारणम् तथा प्रभवति ब्रह्मन् सर्वपापहरा सरित् गंगा देवाङ्गनाङ्गानाम् अनुलेपनपिञ्जरा वामपादाम्बुजङ्गुष्ठा नखस्रोतो विनिर्गताम् विष्णुर्विवर्तयां भक्त्या शिरसा हर्निशं ध्रुवा सप्त सप्तर्षयो यस्या प्राणायामपरायणाः तिष्ठन्ते वेचिमालाभिरुह्यमान जटाजले वायुर्गसन्ततिर्यस्या प्लावितं शशिमण्डलम् भूयोऽधिकतरं कान्ते वहत्येतु अक्षये मेरुपृष्ठे पतत्युच्चे निष्क्रान्ता शशिमण्डलात् जगतः पावनार्थाय प्रयाते च चतुर्दिशम् सीता चालकनन्दाता चक्षुरभुद्रा च संस्थिता एके वाचा चतुर्भेदा दिग्भेदा गतिलक्षणा भेदं चालकनन्द्याख्यं यस्या सर्वोऽपि दक्षिणम् ददार शिरसा प्रीत्या वर्षाणामधिकं शतम् शम्भुर्जटाकलापाश्च विनिष्क्रान्ता सतिस्तकरा प्लावयित्वा दिवमनिन्य या पापान् सगरात्मजान् स्नातस्या सलिले यस्या सद्यः पापं प्रणश्यते अपूर्वपुण्यप्राप्तिश्च सद्यो मैत्रेय्य जायते दत्तापितृभ्यो यत्राप्यस्तनये श्रद्धयान्विते क्षमाशतं प्रयच्छन्ति तृप्तिमैत्रेय्य दुर्लभम् यस्यामिष्टां महायज्ञैर्यज्ञेशं पुरुषोत्तमम् द्विजभूपा परां सिद्धिं मुवापुरुदिविचेह च स्नानादिद्धोतपापाश्च यज्जलैर्यतस्तता केशवासक्तिमनसा प्राप्ता निर्वाणमुत्तमम् श्रुताभिलसिता दृष्ट्वा स्पृष्टा पीतावगाहिता या पावयति भूतानि कीर्तिता च दिने दिने गंगा गंगेति यैर्नाम योजनानां शतेष्वपि स्थितैरुच्चारितं हन्ते पापं जन्मत्रयार्जितम् यथा सा पावनायालं त्रयाणां जगतामपि समदभूता परं तत्तो तृतीयं भगवत्पदम् इति श्रीविष्णुपुराणे द्वितीये अंशे अष्टमोऽध्यायः। अथ नवमोऽध्यायः ज्योतिश्चक्र और शिशुमार चक्र। श्री पराशर उवाच तारामयं भगवता शिशुमाराकृते प्रभो दिवि रूपं हरिर्यत्तु तस्य पुच्छे स्थितो ध्रुवा सैष भ्रमन् भ्रामयते चन्द्रादित्यादिकान् ग्रहान् भ्रमतन्तो तं यान्ति नक्षत्राणि च चक्रवत् सूर्या चन्द्रमसो तारा नक्षत्राणि ग्रहे सह वातानेकमयैर्बन्धैर्ध्रुवे बद्धानि तानि वै शिशुमाराकृते प्रोक्तं यद्रूपं ज्योतिषां दिवे नारायणो यनं धाम्नां तस्याधारा स्वयं हृदे उत्तानपादपुत्रस्तु तमाराध्या जगत्पतिम् सा तारा शिशुमारस्य ध्रुवपुच्छे व्यवस्थिता आधार शिशुमारस्य सर्वाध्यक्षो जनार्दनः ध्रुवस्य शिशुमारस्तु ध्रुवे भानुर्व्यवस्थितः तदाधारं जगच्चेदं सदैवासुरमानुषम् येन विप्रविधानेन तन्ममे कर्मणा शृणु विवस्वान्नष्टिभिर्मासे राधायोपरसात्मिका वर्षत्यम्बो ततश्चान मन्नादप्यखिलं जगत् विवस्वानञ्च विस्तीक्ष्णे राधाया जगतो लजलम् सोमं पुष्णात् पृथेन्दुश्च वायुना मीडयर्दिवे
नालर्विक्षेपितेभ्रेषु धूमाग्न्यनिलमूर्तिषु न पश्यन्ते तस्तेभ्यो जलान्यभ्राणितान्यता अभ्रस्ता प्रपन्त्यापो वायुना समुदीरिता संस्कारं कालजनितं मैत्रेया साध्य निर्मला सरिता समुद्रभौमास्तु तथा प्राणि संभवा चतुष्प्रकारा भगवान् न दत्ते सविता मुने आकाश गंगा सलिलं तथा दायगवस्तिमान् अनभ्रगतमेर्वोर्व्यां सद्याक्षपतिरश्मिभिः तस्य संस्पर्श निर्धूता पापपङ्कोद्विजोत्तमः न याति नरकं मृत्यो दिव्यं स्थानं हि तत्स्मृतं दृष्टसूर्यं हि तद्वारे पतत्यर्भिरभिनद्विवा आकाश गंगा सलिलं तद्गोभिक्षिप्यते रवे कृत्तिकादिषु वृक्षेषु विषमेषु च यद्दिवा दृष्टार्कापतितं येयं तदाङ्गं दिगजोग्गितं युष्मच्छेषु यत्तोऽयं पतत्याकोर्जितं दिवा तत्सूर्यरश्मिभिः सर्वं समादाय निरस्यते उभयं पुण्यमत्यर्थं नृणां पापभयापहम् आकाशगंगा सलिलं दिव्यं स्नानं महामुने यत्तु मेघे समुश्लिष्टं वारि तत्प्राणिनां द्विजा पुष्णात्योषधयः सर्वा जीवानायामृतं हि तत् तेन वृत्तिं परां नीता सकलश्चौषधि गणः साधका फलमापान्ता प्रजानां द्विजजायते तेन यज्ञान् यथा प्रोक्तान् मानवा शास्त्रचक्षुषः कुर्वन्त्याहरतश्चैश्च देवानाप्यायन्ति ते एवं यज्ञाश्च वेदाश्च वर्णाश्च वृष्टिपूर्वका सर्वे देवकिनायाश्च सर्वे भूतगणश्च ये वृष्टादमिदं सर्वं मन्नं निष्पाद्यते यया सापि निष्पाद्यते वृष्टि सवित्रा मुनिसत्तम आधारभूता सवितुर्ध्रुवो मुनिविरोत्तमः ध्रुवस्य शिशुमारोऽसौ सोऽपि नारायणात्मकः हृदि नारायणस्तस्य शिशुमारस्य संस्थितः बिभर्ता सर्वभूतानां मादिभूतः सनातनः इति श्रीविष्णुपुराणे द्वितीये अंशे नवमोऽध्यायः अथ दशमोऽध्यायः 12 सूर्यों के नाम एवं अधिकारियों का वर्णन। श्री पराशर उवाच साशेति मण्डलशतं काष्ठयोरन्तरं दयो आरोहणावरोहाभ्यां भानोरब्धेन या गतिः सारथो दृष्टितो देवैरादित्ये ऋषिभिस्तथा गन्धर्वैरप्सरोभिश्च ग्रामणी सर्पराक्षसे धाता कृतस्थला चैव पुलस्त्यो वासुकिस्तथा रथभृद्ग्रामणी हेतिरस्तम्बुश्चैव सप्तमः एते वसन्ति वै चैत्रे मधुमासे सदैव हि मैत्रेय्या स्यन्दने भानो सप्तमासाधिकारिणः अर्यमा पुलहश्चैव यथोजा पुञ्जिकस्थला प्रहेते कच्छवीरश्च नारदश्च रथे रवे माधवे निवसन्त्येते शुचिसङ्गे निबोध मे मित्रोतिस्तक्षको रक्ष पौरुषे योथ मेनका हाहारथस्तुनश्चैव मैत्रेयेति वसन्ति वै वर्णो वसिष्ठनागश्च सहजन्याहुहुरतः रथचित्रस्तथा शुक्रे वसन्त्याषाढशङ्गके इन्द्रो विश्वावसु श्रोता एलापुत्रस्तथाङ्गिरा प्रम्लोचा च नभस्येते सर्पिकाश्चार्वसन्ति वै विवास्वानुग्रसेनश्च भृगुनानूर्णस्तथा अनुम्लोचा शङ्खपालो व्याघ्रो भाद्रपदे तथा पूषा वासुरुचिर्वातो गौतमोत्था धनञ्जयः सुषेणोऽन्यो घृता चेच वसन्त्याश्वायुजैरवौ विश्वासुर्भारद्वाजा पर्जन्यैरावतौ तथा विश्वाचेसेन जिच्चाप कार्तिके च वसन्ति वै अंशकाश्यपदाचक्षु महापद्मस्ततुर्वशे चित्रसेनस्तथा विद्युन्मार्गशीर्षेऽधिकारिणः ऋतुभर्गस्तथोर्णानुस्फुर्जाकरकोटकस्तथा अरिष्टनेमिश्चैवान्या पूर्वचित्तिर्वप्सरा पौषमासे वसन्त्येते सप्तभास्करमण्डले लोकप्रशासनार्थाय विप्रवर्याधिकारिणः त्वष्टाता जमदग्निश्च कम्बलोत्थातिलोत्तमा ब्रह्मोपेतोत्तरित्यज्ञा धातुराष्ट्रोत सप्तमः माघमासे वसन्त्येते सप्तमेत्रेय भास्करे श्रूयतां चापरे सूर्ये फाल्गुने निवसन्ति ये विष्णुरस्वतरोरम्बा सूर्यवर्चास सत्यजित् विश्वामित्रस्तथा रक्षो यज्ञे पतौ महामुने मासे स्वेतु मैत्रेय्या वसन्त्येते तु सप्तकाः सवितुर्मण्डले ब्रह्मन् विष्णुशक्तिपबृंहिता स्तुवन्ते मुनयः सूर्यं गन्धर्वैर्गीयते पुरः नित्यं तत्सरसो यान्ते सूर्यस्यानुनिशाचराः विहन्ते पन्नगायक्षे क्रियते भेषु सङ्ग्रहः बालखिल्यास्तथैवेनं परिवार्यं समास्तते सोऽयं सप्तगणः सूर्या मण्डले मुनिसत्तमा हिमोष्णावारिवृष्टीनां हेतु स्वस्तमयं गतः इति श्रीविष्णुपुराणे द्वितीये अंशे दशमोऽध्यायः अथ एकादशोऽध्यायः सूर्यशक्ति एवं वैष्णवी शक्ति का वर्णन। श्री मैत्रेय उवाच
यदेतद् भगवान्नाह गण सप्तविधूरवे मण्डले हिमतापादे कारणं तन्मया श्रुतं व्यापरश्चापि कथितो गन्धर्वोरगराक्षसां ऋषीणां बालखिल्यानां तथैवाप्सरसां गुरो यक्षाणां च रथैर्भानो विष्णुशक्ति धृतात्मनां किं चादित्यस्य यत्कर्म तन्नानोक्तं त्वया मुने यदि सप्तगणो वारे हिममुष्णं च वर्षते तत्किमत्र रविर्येण वृष्टिसूर्यादितिर्यते विवस्वानुदितो मध्ये यास्त्यस्मित् किं जनः ब्रवीत्येतत् समं कर्म यदि सप्तगणस्य यत् श्रीपराशर उवाच मैत्रेय्य सूर्यतामेतद् यद्भावन परिपृच्छते यथा सप्तगणेप्येका प्रधान्येन्याधिको रवे सर्वशक्ति परा विष्णुर्दिग्गजो साम संहिता सहसात्र हि तपन्त्यङ्घो जगतश्च हिनस्तिया सहस विष्णु स्थितां जगता पालनद्यतः ऋग्गजो साम भूतन्ता सवितुर्द्विजतिष्ठते मासि मासिरविर्यो य तत्र तत्र हि सा परा त्रैमयी विष्णुशक्तिरवस्थानं करोति वै ऋचस्तुवन्ति पूर्वाण्ये मध्याह्ने च यजुंसि वै बृहद्रथन्तरादेने समान्यहं क्षैरविम् अङ्गमे सात्र हि विष्णु ऋग्यजो साम संहिता विष्णुशक्तिरवस्थानं सदादित्ये करोति सा न केवलं रवे शक्तिर्वैष्णवी सा त्रयीमयी ब्रह्माता पुरुषो रुद्रस्त्रयमेतत्रमयीमयम् सर्गादोरिङ्मयो ब्रह्मा स्थितो विष्णुर्यजुर्मयः रुद्रा साममयुन्ताय तस्मात् तस्या शुचिर्ध्वनि एवं सा सात्विकी शक्तिर्वैष्णवी या त्रयीमयी आत्मसप्तगणस्थं तं भास्वन्तं मदितिष्ठते तया चाधिष्ठितः सोऽपि जाज्वलेते रश्मिमे तमः समस्त जगतां नाशं नयति चाखिलम् स्तुवन्ते चैनं मुनयो गन्धर्वैर्गीयते पुरः नित्यन्तोऽप्सरसो यान्ति तस्य चानुनिशाचराः वहन्ते पन्नगायच्छ क्रियते भेषु संग्रहः बालखिल्यास्तथैवेनं परिवार्या समासते नो दैतानास्तमेता च कदाचित् शक्तिरूपधृक् विष्णुर्विष्णु पृथक्तस्य गणसप्ततिविधोऽप्ययम् स्तम्भस्तदर्पणस्यैव योऽयमासन्नतां गतः छायादर्शन संयोगं स तं प्राप्नोत् तथात्मनः एवं सा वैष्णवी शक्तिर्नैवोपेति ततो द्विजः मासानामुमासं भास्वन्तं मध्यास्ते तत्र संस्थितं पितृदेव मनुष्यादीन् ससादाप्यायन् प्रभो परिवर्त्यत्तरहोरात्रं कारणं सविता द्विजा सूर्यरश्मिषु शुम्णायस्तस्मिस्तेन चन्द्रमा कृष्णपक्षे मरे शश्वत् पीयते वै सुधामयः पेतं तं द्विकलं सोमं कृष्णपक्षक्षे द्विजा पिबन्ते पितरस्तेषां भास्करास्तर्पणं तथा आदत्ते रश्मिभिर्यन्तो क्षति संस्थं रसं रविः तमुत्सृजति भूतानां पुष्ट्यर्थं सस्यवृद्धये तेन प्रेणात् शेषाणि भूतानि भगवन्नवे पितृदेव मनुष्यादीन् नवमाप्यायस्यतो पक्षतृप्तिं तु देवानां पितॄणां चैव मासिकीं शश्वतृप्तिं च मर्त्यानां मैत्रेय्यार्का प्रयच्छति इति श्रीविष्णुपुराणे द्वितीये अंशे एकादशोऽध्यायः। अथ द्वादशोऽध्यायः नवग्रहों का वर्णन तथा लोकांतर संबंधी व्याख्यान का उपसंहार। श्री पराशर उवाच रथस्ते चक्र सोमस्य कुन्दाभास्तस्य वाजिनः वाम दक्षिणतो युक्ता दशतेन चरत्यसो वेत्याश्रयाणि रिक्षाणि ध्रुवाधारेण वेगिना रासवृद्धे क्रमस्थस्य रश्मीनां सवितुर्यथा अर्कस्यैव हितस्यास्व सकृद्युक्ता वहन्ति ते कल्पमेकं मुनिश्रेष्ठ वारिगर्भ समुद्भव क्षेणं पेतं सुरे सोम मप्यायदीप्तिमान् मैत्रेयककलं सन्त रश्मिनैकेन भास्करः क्रमेण येन पीतो स देवस्तेन निशाकरम् आप्यायत्यनुदन्नं भास्करो वारितस्करः संवृतं चार्धमासेन तत्सोमस्थं सुधामृतं पिबन्ति देव मैत्रेय्या सुदाहारा यतोमरा 33 सहस्राणि 33 शतानि च 33 तथा देवा पिबन्ति क्षणदातकम् कालाद्वयात् विष्टस्तु प्रविष्टा सूर्यमण्डलम् अमाख्य रश्मो वसते अमावस्या ततः स्मृता अप्सु तस्मिन् होरात्रे पूर्वं विशति चन्द्रमा ततो वेरत्सु वसते प्रत्यात्यर्कं ततः क्रमात् छिनत्ते वेरदो यस्तु वीरुसंस्थे निशाकरे पत्रं वा पातयत्येकं ब्रह्महत्या स विन्दते सोमं 15 भागे किञ्चित् शिष्टे कलात्मके अपराह्णे पितृगणा जगन्यं पर्युपासते
पिबन्ति द्विकलाकारं शिष्टा तस्य कलातु या सुधामृतमयी पुण्यां तामिन्दो पितरो मुने निःसृतं तदमावस्यां गभस्तिभ्य सुधामृतं मासं तृप्तिमवाप्याग्रहं पितरं सन्ति च निर्वृता सौम्यां बर्हिषदश्चैव अग्निश्वाताश्च ते त्रिधा एवं देवांसते पक्षे कृष्णपक्षे तदा पितॄन् वेदश्चामृतमये शीतेरप्राणमाणुभे वीरदोषद निष्पत्त्या मनुष्या पशुकीटकान् अप्यायति शीतांशु प्रकाशाल्लादनेन तु वायव्यग्नि द्रव्य संभूतो रतश्चन्द्रसुतश्च च पिशङ्गैस्तुरगर्युक्ता सोष्ठाभिर्वायुवेगिभिः सर्वरोतास्तु नासर्को भुक्तो भूसम्भविर्हये सोपासङ्गपताकस्तो शुक्रस्यापि रथो महान् अस्वास्वाकाञ्चन श्रीमान् भौमस्यापि रथो महान् पद्मरागारुणैरस्वे संयुक्तो वन्यसम्भवे अष्टाभि पाण्डुरैर्युक्तो वाजवे काञ्चनो रथः तस्मिंस्तिष्ठति वर्षान्ते राशो राशो बृहस्पतिः आकाशसम्भवैरस्वे शबले स्यन्दनस्युतम् तमारोह्य शनैर्याति मन्दगामी शनिश्चरः स्वर्भानोत्तरगाह्यष्टो हिङ्गामाधूसरं रथम् सकृद्युक्तास्तु मैत्रेय्या वहन्त्याविरतं सदा आदित्यान्निस्तृतौ राहुः सोमं गच्छति पर्वसु आदित्यमेति सोमाच्च पुनः सौरेषु पर्वसु तथा केतुरथस्तस्वा अप्सश्चोवातरं हसः पलालधूमवर्णाभा लाक्षारसनिवारुणा एते मया ग्रहाणां वै तवाख्याता रथा नव सर्वे ध्रुवे महाभागा प्रबद्धा वायुरश्मिभिः ग्रहर्क्षतारधिष्णाने ध्रुवे बध्यान्नशेषता भ्रमन्त्युच्चितचारेण मैत्रेय्यानिलरश्मिभिः यावत्यंश्चैव तारास्तास्तावन्तो वातरश्मयः सर्वे ध्रुवे निबद्धास्ते भ्रमन्तो भ्रमतन्ति तम् तैलपेडा यथा चक्रं भ्रमन्तो भ्रामयन्ति वै तथा भ्रमन्ति ज्योतिंसि वातविद्धानि सर्वशः अलाता चक्रवद्यान्ते वातचक्रेरितान्विता तस्मान् ज्योतिंसि वहते प्रवहस्तेन सुसस्मृतः सुषुमारस्तु यः प्रोक्तः स ध्रुवो यत्र तिष्ठते सन्निवेशं च तस्यापि शृणुस्व मुनिसत्तमा यदन्न कुरुते पापं तं दृष्ट्वा निशिमुच्यते यावन्त्यश्चैव तारास्ता सुषुमारास्तृता दिवि तावन्तेव तु वर्षाणि जीवत्यभ्यतिकानि च उत्तानपादस्तस्यादो व्यज्ञेयो यतरोत्थनुः यज्ञोद्धरश्च विज्ञेयो धर्ममूर्धान्यमाश्रितः हृदि नारायणश्चास्ते अश्विनो पूर्वपादयो वरुणश्चाद्यमा चैव पश्चिमे तस्य शक्तिनि शेषणा संवत्सरस्तस्य मित्रोपानं समाश्रितः पुच्छैग्निश्च महेन्द्रश्च कश्यपोऽथा ततो ध्रुवः तारकाशुमारस्य नास्तिमेति चतुष्टयम् इत्येषा सन्निवेशोऽयं पृथिव्या ज्योतिषं तथा द्वीपानामुददीनां च पर्वतानां च कीर्तितः वर्षाणां च नदीनां च ये च तेषु वसन्ति वै तेषां स्वरूपमाख्यातं संक्षेप श्रूयतां पुनः यदम्बो वैष्णवकायस्ततो विप्रवसुन्धरा पद्माकारा समुद्भूता पर्वताब्दादि संयुता ज्योतिंसि विष्णुर्भवनानि विष्णु वनानि विष्णुर्गिरयो दिशश्च नद्यः समुद्राश्च स एव सर्वं यदस्ति यन्नास्ति स विप्रवर्या ज्ञानस्वरूपो भगवान्यतो सा विशेषमूर्तिर्न तु वस्तुभूता ततो हि शैलाब्धिधरादिवेदा जानीहि विज्ञान विजृम्भितानि यदा तु शुद्धं निजरूपि सर्वं कर्मक्षये ज्ञानपास्तदोषम् तदा हि संकल्पतरो फलानि भवन्ति नो वस्तुषु वस्तुभेदाः वस्तुस्ति किं कुत्रचिदादिमध्यं पर्यन्तहीनं सततैकरूपं यच्चान्यथा त्वं द्विजयाति भूयो न तत्तथा तत्कुतोति तत्त्वं मही घटत्वं घटतः कपालिका कपालिका चूर्णरजस्ततूणो जने स्वकर्मस्तिमितात्मनिश्चये रालक्ष्यते ब्रोहि किमत्र वस्तु तस्मान्न विज्ञानमृतेस्ति किञ्चित् क्वचित् कदाचित् द्विजवस्तु जातम् विज्ञानमेकं निजकर्म भेद विभिन्नचित्तिर्बहुधाभ्युपेतम् ज्ञानं विशुद्धं विमलं विशोकम् अशेषलोभादिनिरस्तसङ्गम् एकं सदैकं परमः परेश स वासुदेवो नयतोऽन्यदस्ति सद्भाव एवं भवतो मयोक्तो ज्ञानं यथा सत्यमसत्यमन्यत् एतत्तु यत्संव्यवहारभूतं तत्रापि चोक्तं भुवनाश्रितं ते यज्ञः पशुरवन्निरशेष ऋत्विक् सोमः पुरा स्वर्गमयश्च कामः इत्यादि कर्म श्रुतिमार्गदृष्टं भूरादिभोगाश्च फलानि तेषां यच्चेतद्भुवनगतं मया तवोक्तं सर्वत्र व्रजति हि तत्र कर्मवश्यः ज्ञात्वैवं ध्रुवमचलं सदैकरूपं तत्कुर्याद्विशति हि येन वासुदेवम् इति श्रीविष्णुपुराणे द्वितीये अंशे 12ोऽध्यायः अथ 13ोऽध्यायः भरतचरित्र
श्रीमैत्रेय उवाच भगवन् सम्यगाख्यातं यत् पृष्टोऽसि मया किल भूसमुद्रादिसरितं संस्थानं ग्रहसंस्थिते विष्णवाधारं यथा चेतत् त्रैलोक्यं समवस्थितं परमार्थस्तु ते प्रोक्तो यथा ज्ञानं प्रधानतः यत्वेतद् भगवानाः भरतस्य महीपते श्रोतुमिच्छामि चरितं तन्ममाख्यातुमर्हसि भरतः स महीपाला शालग्रामे वसत् किल योगयोक्ता समाधाय वासुदेवे सदा मनः पुण्यदेशप्रभावेण ध्यायतश्च सदा हरिं कथं नो न भवनमुक्तिर्यदभूत् स द्विज पुनः विप्रत्वे च कृतं तेन यदभूयासु महात्मना भरतेन मुनिश्रेष्ठा तत्सर्वं वक्तुमर्हसि श्रीपराशर उवाच शालग्रामे महाभागो भगवन्यस्तमानसः स उवास चिरं कालं मैत्रेय पृथिवीपते अहिंसादिष्वशेषेषु गुणेषु गुणिनां वरः अवाप परमं काष्ठं मनसश्चापि संयमे यज्ञेशाच्युत गोविन्द माधवानन्त केशव कृष्ण विष्णु ऋषिकेश वासुदेव नमोऽस्तुते इति राजाः भरतोर्हरिर्नामानि केवलं नान्यज्जगाद मैत्रेय किञ्चित् स्वप्नप्रान्तरेऽपि च एतत्पदन्तरर्थं च विना नान्यद्चिन्तयत् समित् पुष्पकुशादानं चक्रे देव क्रियाक्रिये नान्यानि चक्रे कर्माणि निसङ्गो योगतापसः जगाम सोऽभिषेकार्थं मेकदातु महानदीं सस्नो तत्र तदा चक्रे स्नानस्यान्तरक्रिया अथ जागाम तत्तेरं जलं पातु पिपासिता आसन्ना प्रसवा ब्रह्मन्नैकेव हरणीवनात् तथा समभवत् तत्र पीतप्राये जले तथा सिंहस्य नादः सुमहान् सर्वप्राणी भयङ्करः तथा सा सहसा त्रासाद्वाप्लुता निम्नता कृतम् अत्युच्चारोहणेनास्य नद्यां गर्भः पपातः तमुह्यमानं वेगेन वेचिमाला परे प्लुतम् जग्राह स नृपो गर्भात् पतितं मृगपोतकं गर्भप्रच्युतदोषेण प्रोतुङ्गाक्रमणेन च मैत्रेयसापि हरिणी पपात च ममार च हरिणीं तां विलोक्याथ विपन्ना नृपतापसः मृगपोतं समादाय निजमाश्रममागतः चकारानुनितं चासो मृगपोतस्य वै नृप पोषणं पुष्यमाणश्च सतेन बभ्रते मुने चचाराश्रमपर्यन्ते तृणानि गहनेषु सा दूरं गत्वा च शार्दूलात् त्रासादभ्याययो पुनः प्रातर्गत्वाति दूरं च सायमायात्यथाश्रमम् पुनश्च भरतस्यास्य भूद्रश्रामस्तुताजिरे तस्य तस्मिन् मृगे दूरा समीपा परिवर्तने आसीत् चेता समासक्तं नयायान्मन्यतो द्विजा विमुक्तराज्यतनया प्रोज्जिता शेषबान्धवः मम त्वं सा चकारोच्चेत् तस्मिन् हरिणबालके किं मृगैर्भक्षितो व्याघ्रे किं सिंहेन निपातितः चिरायमाणे निष्क्रान्ते तस्यासीदिति मानसम् एषा वसुमती तस्य खुराग्रक्षतकर्बुरा प्रीतये मम जातोऽसो क्वममेण बालकः विषाणाग्रेण मदबाहुं कण्डूयन परोहिसः क्षेमेणाभ्यागतोरण्यादपि मां सुकहिष्यति एते लोन्नशिकास्तस्य दशनेरर्चितगोद्गरे कुशाकाशा विराजन्ते बटवा सामगा इव इत्थं चिरगते तस्मिन् चक्रे मानसं मुने प्रेते प्रसन्नवदना पार्श्वस्थे च भवन मृगे समाधे भङ्गतस्यासेन तन्मयत्वादृतात्मनः सन्त्यक्त राज्यभोगर्दे स्वजनस्यापि भूपतेः चपलं चपले तस्मिन् दूरगं दूरगामिनि मृगपोते भवच्चित्तं स्थिरवत्तस्य भूपते कालेन गच्छता सोऽथा कालं चक्रे महीपतिः पितेव शासनपुत्रेण मृगपोतेन वीक्षितः मृगमेव तदाद्राक्षेत् त्यजन प्राणान् सवावपे तमन्यत्वेन मैत्रेय नान्यत् किञ्चित् तदञ्चिन्तयत् ततश्च तत्कलाकृतां भावनां प्राप्य तादृशीं जम्बो मार्गे महारण्ये जातो जातिस्मरो मृगः जातिस्मरत्वाद्विक्रम संसारसदयुक्तमः विहाय मातरं भूया शालग्राममुपायय शुष्के तृणे तथा पर्णे स कुर्वान्यतपोषणं मृगत्वा हेतुभूतस्य कर्मणो निष्कृतिं यय तत्र च सृष्टदेहोऽसो जज्ञे जातिस्मरो द्विजः सदाचारवतां शुद्धे योगिनां प्रवरे कुले सर्वविज्ञान संपन्न सर्वशास्त्रार्थ तत्त्ववित् अपश्यस्य मैत्रेय आत्मानं प्रकृते परम् आत्मनोधिगत जाज्ञानो देवादीनि महामुने सर्वभूतान्यभेदेन सददर्श तदात्मनः न पपाठ गुरु प्रोक्तं कृतोपनयन श्रुतिं न ददर्श च कर्माणि शास्त्राणि जगृहे न च उक्तोऽपि बहुशः किञ्चित् जडवाक्यम् अभाषत तदप्यसंस्कारगुणं ग्राम्यवाक्योत्संसृतम् अपद्वस्तवपुस्तोपे मलिनाम्बरदिग्विजः क्लिन्नदन्तात्तर सर्वे परिभूता सनागरे
सम्मानना परां हानिं योगार्धे कुरुते यतः जनेनावमतो योगे योगसिद्धिं च विन्दते तस्माच्चरेत् वै योगे सतां धर्ममदूषयन् जना यथावमन्येरा गच्छेयुर्नैव सङ्गतिं हिरण्यगर्भवचनं विचिन्त्येथं महामतिः आत्मानं दर्शयामास जडोन्मत्ताकृतिं जने भुङ्क्ते कुलमास वीरांसे साकं वन्यफलं कणान् यद्यदाप्नोति सुबहो तदत्ते कालसंयमम् पितरयो परते सोता भ्रातृभ्रातृय बन्धवे कारिता क्षेत्रकर्मादे कदन्नारारयोषितः सतोक्षापेन वायवो जडकरे चात्कर्मणे सर्वलोकोपकरणं बभूवाहारवेतनः तं तादृशम संस्कारं विप्राकृत्य विचेष्टितं क्षत्ताप्रशतराज्यस्य काल्ये पशुमकल्पयत् रात्रौ तं समलङ्कृत्य वेषस्य विधानतः अधिष्ठितं महाकाले ज्ञात्वा योगेश्वरं तथा खड्गं समादाय निशितं निशसा तथा क्षत्रारं कोरकर्माणां मच्छिन्नत्कण्ठमूलतः स्वपार्षदयुता देवे पपोरुद्रमुल्बणं ततः सौबेरराजस्य प्रयातस्य महात्मनः विष्टिकर्तात् मन्येत विष्टियोग्योतिप्यपि तं तादृशं महात्मानं भस्मच्छन्नमिवानलं क्षत्ता सौबेरराजस्य विष्टियोग्यं मन्यत स राजा शिबिकारूढो गन्तुं कृतमतिर्द्विजा भवो वेक्षुमती तीरे कपिलस्वेरवस्त्रं श्रेया किमत्र संसारे दुःखप्राये नृणामिते प्रष्टुं तं मोक्षधर्मज्ञं कपिलाख्यं महामुनिम् उवाह शिविकां तस्य क्षतुर्वचनचोदितः नृणां विष्टे गृहीतानां मन्येषां सोऽपि मध्यगः गृहीतो विष्टिना विप्र सर्वज्ञानैकभाजनः जातिस्मरो सोपापस्य क्षयकाम उवाहतां ययो जडमति सोता युगमात्रावलोकनं कुर्वन् मतिमतां श्रेष्ठस्तदन्ये त्वरितं ययो विलोक्या नृपते सोथा विश्वां शिविका गतिं किमेतदित्याह समं गम्यतां शिविका वः पुनस्तथैव शिविकां विलोक्य विषमां हिसा नृपा किमेतदित्याह भवद्भिर्गम्यतेऽन्यथा भूपतेर्वदतस्तस्य श्रुत्वेतं बहुशो वचः शिविका वाहका प्रोचौ रयं याति यसत्वरं राजोवाच किं श्रान्तोऽस्य मलद्वानं तयोधा शिविका मम किमायास सहो न त्वं पीबानस निरीक्षसे ब्राह्मण उवाच नाहं पीबान चैवोढा शिविका भवतो मया न श्रान्तोऽस्मि न चायासो सोढभ्योऽस्ति महीपते राजोवाच प्रत्यक्षं दृश्यते पेबा नद्यापि शिविका त्वयि श्रमश्च भारोद्वहने भवत्येव हि देहिनां ब्राह्मण उवाच प्रत्यक्षं भवता भूप यदृष्टं मम तद्वद बलवान् बलश्चेते वाचं पश्चाद्विशेषणं त्वयोढा शिविका चेति त्वयद्यापि च संस्थिता मिथ्ये तत्र तु भावान् शृणोतु वचनं मम भूमौ पादयुगं त्वास्ते जङ्गे पादद्वये स्थिते ऊर्वो जङ्गद्वयावस्थो तदाधारं तथोदरं वक्षस्थलं तथा बाहुस्कन्धो चोदर संस्थितौ स्कन्धाद्विस्तृते शिविका मम भारोऽत्र किं कृतः शिविकायां स्थितं चेदं वपुस्तद्वपुलक्षितं तत्र त्वमहप्यत्र प्रोच्यते चेदमन्यथा अहं त्वं च तथान्ये च भूते रुह्याम पार्थिव गुणप्रवाह पतितो भूतवर्गोऽपि यत्ययं कर्मवस्या गुणश्चेते सत्त्वाद्या पृथिवे पते अवेद्या सञ्चितं कर्म तच्चाशेषेषु जन्तुषु आत्मा शुद्धोऽक्षरः शान्तो निर्गुण प्रकृते परः प्रवृद्ध्यप्यचयो नास्य एकस्याखिल जन्तुषु यदा नोपचयस्तस्य न चैवापचयो नृप तदा पेबानसेत्तेत्थं कया युक्त्वा त्वयेरितं भूपादजङ्गा कट्यौ जठरादिषु संस्थिते शिबिकेयं यथा स्कन्धे तथा भारासमस्त्वया तथा निर्जन्तुभिर्भूप शिबिकोढा न केवलं शैलाद्रुमगृहोत्थोत्वे पृथिवी सम्भवोऽपि वा यदा पुंसा पृथग्भावा प्राकृते कारणिर्नृप षोडभ्यस्तु तदा यासा कथं वा नृपते मया यद्द्रव्या शिबिका चेयं तद्द्रव्यो भूतसङ्ग्रहः भवतो मेऽखिलस्यास्य ममत्वेनोपबृंहितः श्रीपराशर उवाच एवमुक्त्वा भवनमौने सा शिबिकां द्विजा सोऽपि राजावतीर्योऽव्यां तत्पादो जगृहे त्वरन् राजोवाच भो भो विसृज्य शिबिकां प्रसादं कुरु मे द्विजा कथ्यतां को भवानत्र जन्मरूपधरस्थितः यो भावान्निमित्तं वा यदा गमनकारणं तत्सर्वं कथ्यतां विद्वन् मह्यं शुश्रुवे त्वया ब्रह्मण उवाच श्रूयतां सोऽहमित्येतद् वक्तुं भूप न शक्यते उपभोगनिमित्तं च सर्वत्रागमनक्रिया सुखदुःखोपभोगो तो देहाद्युपपादको धर्माधर्मोद्भवो भोक्तुं जन्तुर्देहातिमृच्छते सर्वस्यैव हि भूपाल जन्तु सर्वत्र कारणं धर्माधर्मो यतः कस्मात् कारणं पृच्छते त्वया राजोवाच
धर्मो न संदेह सर्वकार्येषु कारणम् उपभोग निमित्तं च देहादेहान्तरागमः यद्वेतद् भवता प्रोक्तं सोऽहमित्येतदात्मनः वक्तुं न शक्यते श्रोतं तन्मेच्छा प्रवर्तते योऽस्ति सोऽहमिति ब्रह्मन् कथं वक्तुं न शक्यते आत्मन्येष न दोषाय शब्दोऽहमिति यो द्विजा ब्राह्मण उवाच शब्दोऽहमिति दोषाय नामन्येष तवेव तत् अनात्मन्यात्मविज्ञानं शब्दो वा भ्रान्तिलक्षणः जिह्वा ब्रवीत्यहमिति दन्तोष्ठोतालुके नृप एतेनाहं यतः स्वर्वे वाङ्निष्पादन हेतवः किं हेतुभिर्वदत्येषा वागेवाहमिति स्वयम् अताप्येवानसित्येतद् वक्तुमित्थं न युज्यते पिण्ड पृथग्यतः पुंसा शिरापाण्यादिलक्षणः ततोऽहमिति पुत्रेतां संज्ञा राजन् करोम्यहम् यदन्तोऽस्ति परः कोऽपि मत्तः पार्थिव सत्तमः तदेषोऽहमयं चान्यो वक्तुमेवमपेक्ष्यते यदा समस्तदेहेषु उपमानको व्यवस्थितः तदा हि को भवान् सोऽहम् इत्येतद् विफलं वचः त्वं राजा शिबिका चेयं मिमेवाह पुरःसरा अयं च भवतो लोको न सेदत् निपोच्यते वृक्षादारो ततश्चेयं शिबिका त्वदधिष्ठिता किं वृक्षसंज्ञा वा स्याद्दारुणसंज्ञाथवा नृप वृक्षारूढो महाराजो नायं वदति ते जनः न च दारुणि सर्वस्त्वां ब्रवीति शिबिका गतम् शिबिकादार संघातो रचनास्थिति संस्थितः अन्विष्यतां नृपश्रेष्ठ तद्भेदे शिबिका त्वया एवं छत्रशलाकानां पृथङ्भावे विभिष्यताम् त्वया तं छत्रमित्येषा न्यायस्त्वे तथा मये पुमास्त्रे गौरजो वाजे कुञ्जरो विहगस्तरो देहेषु लोकसंज्ञेया विज्ञेया कर्महेतुषो पुमान् न देवो न नरो न पशुर्न पादपः शरीराकृतिभेदास्तु भूपे कर्मयोनयः वस्तु राजेति यल्लोके यच्च राजभटात्मकम् तथान्यश्च नृपोत्थं तन् न सत्सङ्कल्पमनामयम् यत्तु कालान्तरेणापि नाना संज्ञामुपेति वै परिणामादिसम्भूतां तद्वस्तु नृपतच्च किम् त्वं राजा सर्वलोकस्य पितुः पुत्रो रिपुः पत्न्या पते पिता सूनो किं त्वां भूप वदाम्यहम् त्वं किमेतच्छिर किं नो ग्रीवा तव तथोदरम् किमुपादादिकं त्वं वा तवेतत् किं महीपते समस्तावयवेभ्यस्त्वं पृथक् भूजा व्यवस्थितः कोऽहमित्यत्र निपुणो भूत्वा चिन्तय पार्थिव एवं व्यवस्थिते तत्त्वे मयाहमिति भाषितुम् पृथक्करणनिष्पाद्यं शक्यते नृपते कथम् इति श्रीविष्णुपुराणे द्वितीये अंशे त्रयोदशोऽध्यायः अथ चतुर्दशोऽध्यायः जड़ भरत और सौवीर नरेश का संवाद। श्री पराशर उवाच निशम्य तस्येति वचा परमार्थ समन्वितम् प्रस्रयावनतो भूत्वा तमाह नृपतिर्द्विजम् राजोवाच भगवन् त्वया प्रोक्तम् परमार्थमयं वचः श्रुते तस्मिन् भ्रमन्ते वा मनसो मम वृत्तयः एतद् विवेकविज्ञानं यदशेषेषु जन्तुषु भवता दर्शितं विप्र तत्परं प्रकृतिर्महत् नाहं वहामि शिबिकां शिबिका न मयि स्थिता शरीरमन्यदस्मत्तो येनेयं शिबिका धृता गुण प्रवृत्य भूतानां प्रवृत्ति कर्म चोदिता प्रवर्तन्ते गुणा ह्येते किं ममेति त्वयोदितम् एतस्मिन् परमार्थज्ञा मम श्रोत्रा पथं गते मनो विपुलता मेते परमार्थित गता गतम् पूर्वमेव महाभागं कपिलार्षिमहं द्विजा प्रष्टुम्यभ्युगतो गत्वा श्रेयः किं तत्र संशमे तदन्तरे च भवता यदि तद्वाक्यमेरितं तेनैव परमार्थार्थं त्वयि चेता प्रधावते कपिलर्षे भगवता सर्वभूतस्य वै द्विजः विष्णोरंसो जगन्मोहान् आशायोर्वेमुपागतः स एव भगवान् नूनम् अस्माकं हितकाम्यया प्रत्यक्षतामत्र गतो यथेतद् भगवतोच्यते यन्मय्यं प्रणता ज्ञात्वं यच्छ्रेया परमं द्विजा तद्वदाखिल विज्ञान जलवेच्युत्तदिर्भवान् ब्राह्मण उवाच भूप पृच्छसि किं श्रेया परमार्थं तु पृच्छसे श्रेयस्य परमार्थानि अशेषाणि च भूपते देवताराधनं कृत्वा धनसम्पदमिच्छते पुत्रान्निच्छति राज्यं च श्रेयस्तस्यैव तन्नृपा कर्मयज्ञात्मकं श्रेया फलं स्वर्गाप्तिलक्षणं श्रेया प्रदानं च फले तदेव न विसंहिते आत्मा ध्येया सदा भूप योगयुक्तस्तथा परम् श्रेयस्तस्यैव संयोग श्रेयो यः परमात्मनः श्रेयांसेवमनेकानि शतशोथा सहस्रशः सन्यत्र परमार्थास्तु न त्वेते श्रूयतां च मे धर्माय त्यजते किन्नु परमार्थो धनं यदे व्ययश्च क्रियते कस्मात् कामप्राप्त्युतलक्षणम् पुत्रश्चेत् परमार्थः स्यात् सोऽप्यन्यस्य नरेश्वरः परमार्थभूतशून्यन्य परमार्थो हि तत्पिता एवं च परमार्थोऽस्ति जगत्यस्मिन् चराचरे परमार्थो हि कार्याणि कारणानामशेषतः राज्यादिप्राप्तिरित्रोक्ता
परमार्थतया यदि परमार्था भवन्त्यत्र न भवन्ति च वै ततः ऋग्यजोषां निष्पाद्यं यज्ञकर्मत्मतं तव परमार्थभूतं तत्रापि श्रूयतां गदतो मम यत्तु निष्पाद्यते कार्यं मृदा कारणभूतया तत्कारणानुगमनात् ज्ञायते नृपमेमण्यम् एवं विनाशि विद्रव्ये समिद्याजकुशादिवे निष्पाद्यते क्रियाया तो सा भवित्रे विनाशिनी अनाशे परमार्थश्च प्राज्ञैरभ्युपगम्यते तत्तु नाशिन सन्देहो नाशि द्रव्योपपादितम् तदेवा फलदं कर्म परमार्थो मतस्तव मुक्ति साधन भूतत्वा परमार्थो न साधनम् ध्यानं चैवात्मनो भूप परमार्थ शब्दितम् भेदकारे परेभ्यस्तु परमार्थो न भेदवान् परमात्मात्मान योग परमार्थ इतिष्यते मिथ्ये तदन्यद्रव्यम् नेति तद्द्रव्यतां यतः तस्मात् श्रेयांस शेषाणि नृपेतानि संशयः परमार्थस्तु भूपाल संक्षेपाक्षूयतां मम एको व्यापे समशुद्धो निर्गुण प्रकृते परः जन्म वृद्ध्यादिरहित आत्मा सर्वगतो व्ययः परज्ञानमयो सद्भिर्नाम जात्यादिभिर्भवे न योगावन्न युक्तो भून्नैव पार्थिव योक्ष्यते तस्यात्मा परदेहेषु सतोऽप्येकमयं हि यत् विज्ञानं परमार्थो द्वैतिनोऽत्यतदर्शिनः वेणुरन्ध्रप्रभेदेन भेद षड्जातिसंज्ञितः अभेदव्यापिनो वायोस्तथा परमात्मनः एकस्वरूप भेदश्च बाह्यकर्म प्रवृत्तिजः देवादिभेदे पदुस्ते नास्त्येवा वर्णे हि सः इति श्रीविष्णुपुराणे द्वितीये अंशे चतुर्दशोऽध्यायः अथ पंचदशोऽध्यायः ऋभुका निदाघको अद्वैत ज्ञानोपदेश श्रीपराशर उवाच इत्युक्ते मौनिनं भूयश्चिन्तयानं महीपतिं प्रत्युवाचात विप्रोस्ता वद्वेतान्तर्गतां कथां ब्राह्मण उवाच श्रूयतां नृपशार्दूल यद्गीतं निपुणः पुरा अवबोधं जनयता निदाघस्य महात्मनः ऋवुर्नामा भवति पुत्रो ब्रह्मण परिमिष्ठिनः विज्ञातत्वसद्भाव निसर्गादेव भूपते तस्य शिष्यो निदाघो भूत्पुलस्त्यतनया पुरा प्रादादशेष विज्ञानं स तस्मै परया मुदा अवाप्त ज्ञानतन्त्रस्य न तस्याद्वैतवासना सारिभुस्तर्कयामास निदाघस्य नरेश्वरः देविकायास्तटे वीर नगरं नाम वै पुरम् समृद्धमतिरम्यं च पुलस्तेन निवेशितम् रम्योपवनपर्यन्ते स तस्मिन् पार्थिवोत्तमः निदाघो नाम योगज्ञ ऋभुशिष्यो वसत्पुरः दिव्ये वर्षसहस्रे तु समतीते तत्पुरम् जगाम स ऋभुशिष्यं निदाघमवलोककः स तस्य विश्वदेवान्ते द्वारलोकनगोचरे सिदस्तेन गृहीतार्घो निजवेश्म प्रवेशितः प्राक्षालिताङ्घ्रिपाणे च कृतासन परिग्रहम् उवाच स द्विजश्रेष्ठो भुज्यतामिति सादरम् ऋभु उवाच भो विप्रवर्य भोक्तव्यं यदन्नं भवतो गृहे तत्कथ्यतां कदन्नेषु न प्रीति सततं मम निदाघ उवाच सक्तुया कववट्यान् मपुमाना च मे गृहे यद्रोचते द्विजश्रेष्ठ तत्त्वं भुङ्क्षस्त्वयथेच्छया ऋभु उवाच कदन्नानि द्विजेतानि मृष्टमन्नं प्रयच्छ मे संयावपायसादेने द्रप्सफाणितवन्ति च निदाघ उवाच हे शालिनि मद्गेहे यत्किञ्चिदतिशोभनम् भक्षोपसादनं मृष्टं तेनास्त्यान्नं प्रसादय ब्राह्मण उवाच इत्युक्त्वा तेन सा पत्नीं मृष्टमन्यं द्विजस्य यत् प्रसादतवती तद्वै भर्तुर्वचन गौरवात् तं भुक्तवन्तमिच्छातो मृष्टमन्नं महामुनिं निदाघ प्राह भूपाल प्रश्रयावनतस्थितः निदाघ उवाच अपि मे परम तृप्तिरुत्पन्ना तुष्टिरेव च अपि ते मानसं स्वस्थम् आहारेण कृतं द्विजा क्व निवासो भवान् विप्र क्व च गन्तुं समुद्यतः आगम्यते च भवता यतस्तच्च द्विजोच्यताम् ऋभु उवाच युत्सस्य तस्य भुक्तेन्ने तृप्तिर्ब्रह्मण जायते न मे क्षुन्ना भवत् तृप्ति कस्मान् मा परिपृच्छसे वह्निना पार्थिवे धातो क्षिपिते क्षुत्समुद्भवः भवत्यम्बसि चक्षेणे निडां तृडपि जायते क्षोत्रेष्णे देह धर्माख्ये न ममेते यतो द्विजा तथा क्षोत्सम्भवा भाव तृप्तिरत्येव ते सदा मनसा स्वस्थता तुष्टिश्चित्त धर्मा विमो द्विजा चेतसो यस्य तत्प्रेच्छापमानेर्भिर्य उज्जते क्व निवासस्तवेतुक्तं क्व गतासि त्वया कुतश्चागम्यते तत्र तृतीयोऽपि निबोध मे पुमान् सर्वगतो व्यापे आकाशवदयं यतः कुतः कुत्र कु गन्तासेत् एतदप्यवत कथयम् सोह गन्तां न चागन्तां नैकदेशे निकेतनः त्वं चान्ये च न च त्वं च नान्ये नैवाम्यहप्यहम् मृष्टं च मृष्टमप्येषा जिज्ञासा मे कृता तव
किं वक्षसेति तत्रापि श्रूयतां द्विजसत्तम किमस्वाद्वत्वा मृष्टं भुञ्जन्तोऽस्तु द्विजोत्तमः मृष्टमेव यदा मृष्टं तद्वेदोद्वेगकारकम् अमृष्टं जायते मृष्टं मृष्टादुद्विजते दनः आदिमध्यावसानेषु किमन्नं रुचिकारकम् मृण्मयं हे गृह्णं यद्वन् मृदा लिप्तं स्थिरं भवेत् पार्थिवोऽयं तथा देहः पार्थिवे परमाणुभिः यव गोधूममुद्दाते घृतं तैलोपयोददे गुडं फलादिं तथा पार्थिवा परमाणवः तदेतद्भवता ज्ञात्वा मृष्टा मृष्टविचारयत् तन्मनसा मत्तलाम्बे च कार्यं साम्यं हि मुक्तये ब्राह्मण उवाच इत्याकर्ण्यवचस्तस्य परमार्थाश्रितं नृप प्रणिपत्य महाभागो निदाघो वाक्यमब्रवीत् प्रसीद मद्दितार्थाय कथितां यत्त्वमागतः नष्टो मोहस्तवा कर्ण्यवचांस्येतानि मे द्विजा ऋभुरुवाच ऋभुरस्मि तवाचार्य प्रज्ञानादायते द्विजा इह गतोऽहं यास्यामि परमार्थस्तवोदितः एवमेकमिदं विद्धि न वेदि सकलं जगत् वासुदेवाभिधेयस्य स्वरूपं परमात्मनः ब्राह्मण उवाच तथे त्यक्त्वा निदाघेन प्रणिपात पुरस्सरं पूजिता परया भक्त्या इच्छात प्रया भृभुः इति श्रीविष्णुपुराणे द्वितीये अंशे पंचदशोऽध्यायः अथ षोडशोऽध्यायः ऋभु की आज्ञा से निधाग का अपने घर को लौटना। ब्राह्मण उवाच ऋभुर्वर्षा सहस्रे तो समतेते नरेश्वर निदाग ज्ञानदानाय तदेव नगरं ययौ नगरस्य बहिः सौथा निदागं ददृशे मुनिः महाबलपरिवारे पुरं विशति पार्थिवे दूरस्थितं महाभागं जनसम्मर्दवर्जकम् क्षुक्षामकण्ठमायान्तमरण्यासमसृत्कुशं दृष्ट्वा निदागं स ऋभुरुपगम्याभिवाद्य च उवाच कस्मादेकान्ते स्थीयते भवता द्विजा निदाघ उवाच भो विप्राजन सम्मर्दो महानेश नरेश्वरः प्रविवेक्षो पुरं रम्यं तेनात्र स्थीयते मया ऋभुरुवाच नराधिपुत्र कथमश्चेतरो जनः कथ्यतां मे द्विजश्रेष्ठो त्वमभ्यगतो मतो मम निदाघ उवाच योऽयं गजेन्द्रमुनिमत्ता मद्रशृङ्गं समुच्छ्रितम् अधिरूढो नरेन्द्रोऽयं परिलोकस्तथित्तरः ऋभुरुवाच एतो हे गजराजानो युगपद्दर्शिनो मम भवता न विशेषेण पृथक् चिन्नोपलक्षणो तत्कथ्यतां महाभाग विशेषो भवता नयौ ज्ञातुमिच्छाम्यहं गोत्र गजभो वा नराधिपः निदाघ उवाच गजो योऽयमतो ब्रह्मन् नृपसर्पस्यैव भूपते वायावाहक सम्बन्ध को न जानाति वे द्विजा ऋभुरुवाच जानाम्यहं यथा ब्रह्मस्तथा मामवबोधय अदा शब्दनिगद्यं हि किं चोर्ध्वमभिधीयते ब्राह्मण उवाच इत्युक्त्वा सहसारोह्य निदाघ प्राहतं ऋभुं श्रूयतां कथमाप्येष यन्मां त्वं परिपृच्छसे उपर्यं यत्र राज्या त्वमधा कुञ्जरो तथा अवबोधायते ब्रह्मन् दृष्टान्तो दर्शितो मया ऋभुरुवाच त्वं राजेव द्विजश्रेष्ठ स्थितोऽहं गजवद्यते तदेतत्त्वं समाचक्ष्व कथमस्त्वमहं तथा ब्राह्मण उवाच इत्युक्तः सत्वरं तस्य प्रगृह्याचरणाभव निदाघस्त्वाह भगवान् आचार्यस्त्वं मृतध्रुवं नान्यस्याद्वैत संस्कार संस्कृतं मानसं तथा यथाचार्यसतेन त्वां मन्ये प्राप्तमहं गुरुं ऋभुरुवाच तवोपदेशदानाय पूर्वशुश्रूषणादृतः गुरुस्नेहात्रिपुर्नाम निदाघ समुपागतः तदेतदुपदिष्टं ते संक्षेपेण महामते परमार्थसारभूतं यत् तद्वैतम् अशेषतः ब्राह्मण उवाच एवमुक्त्वा यो विद्वान् निदाघं स ऋभुर्गुरुः निदाघोऽप्युदेशेन तेनाद्वैता परो भवत् सर्वभूतान्यभेदेन ददृशे सा सदात्मनः यथा ब्रह्म परो मुक्तिमवाप परमं द्विजः तथा त्वमपि धर्मज्ञ तुल्यात्मरिपुर्बान्धवः भव सर्वगतं जानन् नामात्मन्नवनीपते सदनीलादिभेदेन यथैकं दृश्यते नवः भ्रान्तदृष्टिभिरत्मापि तथैक सम्पृथक् पृथक् एक समस्तं यदि हस्ति किञ्चित् तदुच्यतो नास्ति परं ततोऽन्यत् सोऽहं स च त्वं स च सर्वमेतत् आत्मस्वरूपं त्यज भेदमोहम् श्रीपराशर उवाच इति ऋतस्तेन स राजवर्य तत्याज भेदं परमार्थदृष्टिः स चापि जातिस्मरणाप्तबोध तत्रैव जन्मन्यपवर्गमाप इति भरत नरेन्द्र सारवृत्तं कथयति यश्च शृणोति भक्तियुक्तः सविमलमतिरेतेनात्ममोहं भवति संसरणे सुमुक्तियोग्यः इति श्रीविष्णुपुराणे द्वितीये अंशे षोडशोऽध्यायः इति श्रीपराशरमुनिविरचिते श्रीविष्णुपरत्वनिर्णायके श्रीमद्विष्णुमहापुराणे द्वितीयोऽंशः समाप्तः।
ओम श्रीमन्नारायणाय नमः। श्री विष्णु पुराणम तृतीय अंशे प्रथमोध्यायः। पहले 7 मनवंतरों के मनु, इंद्र देवता, सप्तर्षि और मनुपुत्रों का वर्णन। श्री मैत्रेय उवाच कथिता गुरुणा सम्यक् भूसमुद्रादि संस्थितिः सूर्यादीनां च संस्थानं ज्योतिषां चाति विस्तरात् देवादीनां यथा सृष्टि ऋषीणां चापि वर्णिता चातुर्वर्णस्य चोत्पत्तिस्तिर्यज्ञो निगतस्य च ध्रुवप्रह्लादचरितं विस्तराच्च त्वयोदितं मनवन्तराण्यशेषाणि श्रोतुमिच्छाम्यनुक्रमात् मनवन्तराधिपांश्चैव शक्रदेव पुरोगमान् भवता कथितान्नेतान् श्रोतुमिच्छाम्यहं गुरो। श्रीपराशर उवाच अतीतानागतानेह ज्ञानि मनवन्तराणि वै तान्यहं भवतः सम्यक् कथयामि यथाक्रमम्। स्वायम्भुवं तु कथितं कल्पादावन्तरं मया देवा सप्तर्षयश्चैव यथावत् कथिता मया अत ऊर्ध्वं प्रवक्ष्यामि मनुस्त्वारोचिषस्थितो मनवन्तराधिपान् सम्यक् देवर्षिस्तुत्यांस्तथा पारावारवता सुस्ता देवास्वारोचिषन्तरे विपश्चित् तत्र देवेन्द्रो मैत्रेयासिन महाबलः ऊर्जस्तम्भस्तथा प्राणो वातोऽथ वृषभस्तथा निरयश्च परीवांश्च तत्र सप्तर्षयो भवन् चैत्रकिं पुरुषाद्यश्च सुता स्वारोचिषस्थितो द्वितीयमेतद् व्याख्यातं मन्तरं शृणुचोत्तमम्। तृतीयेऽप्यन्तरे ब्रह्मनुत्तमो नाम यो मनः सुशान्तिर्नाम देवेन्द्रो मैत्रेयासे सुरेश्वरः सुधा नामस्तथा सत्या जपश्चाथ प्रतर्दना वशवर्तिनश्च पञ्चेते गणा 12 स्मृता वसिष्ठतरया ह्येते सप्तर्षयो भवन् अजा परशुदित्ताद्यास्तथोत्तमसोत्तमा तामसस्यान्तरे देवा सुपारा हरयस्तथा सत्याश्च स्तुतयश्चैव 27 गणा शिबिरेन्द्रस्तथा चासीत् शतयज्ञोपलक्षणः सप्तर्षयश्च एतेषां तेषां नामानि मे शृणु ज्योतिधामा पृथुकाभ्याश्चैत्रोऽग्निर्गमनस्तथा पेबरश्चर्षयो ह्येते 7 तत्रापि चान्तरे नरख्याति केतुरूपो जानुजङ्गादयस्तथा पुत्रास्तु तामसस्यास्त्र सत्रा जानसु महाबला पञ्चमेवापि मैत्रेयी रेवतो नाम नामतः मनुर्विभुश्च तत्रेन्द्रो देवाश्चातन्तरे शृणु अमिताभा भूतलता वैकुण्ठा सस्वमेधसः एते देवगणास्तत्र 14 हिरण्यरोमा वेदश्री रुद्रबाहुस्तथा परः वेदबाहुः सुधामा च पर्जन्यश्च महामुनिः एते सप्तर्षयो विप्र तत्र सत्रैव तेन्तरे बलबन्धुश्च सम्भाव्य सत्यकाद्याश्च तत्सुताः नरेन्द्राश्च महावीर्या बभूवुर्मुनिसत्तमा स्वारोचिषतोस्तमस्य तामसो रैवतस्तथा प्रियव्रतान्वया ह्येते 4 मनवस्मृता विष्णुमाराध्य तपसा स राजर्षे प्रियव्रतः मनवन्तराधिपान्नेतां लब्धवानात्मवञ्जसान् षष्ठे मनवन्तरे चासे चाक्षुषाख्य तथा मनुः मनोजवस्तथैवेन्द्रो देवानामनिबोधमे आप्या प्रसूता भव्याश्च पृथुकाश्च दिवोकसः महानुभावा लेखाश्च पञ्चेते यष्टका गणाः सुमेधा विरजाश्चैव हविष्मानुत्तमो मुदुः अतिनामा सहिष्णुश्च 7 सन्निधिचर्षयः उरुपुरुषतद्युम्ना प्रमुखा सुमहाबला चाक्षुषस्य मनोपुत्रा पृथ्वीपतयो भवन् विवस्वत्सुतो विप्र श्राद्धदेवो महद्युतिः मनो संवर्तते धीमान् साम्प्रतं सप्तमेन्तरे आदित्यावसुरुद्राद्या देवाश्चात्र महामुने पुरन्दर तथैवात्र मैत्रेय त्रिदशेश्वरः वसिष्ठ काश्यपोत्थात्रे जमदग्निगौतमः विश्वामित्र भरद्वाजो 7 सप्तर्षयो भवन् इक्ष्वाकुश्च नृगश्चैव दृष्ट सर्यातिरेव च नरेश्यन्तश्च विख्यातो नाभागो रिष्ट एव च कुरुसश्च प्रसूदश्च सुमहालोकविश्रुतः मनोर्वैवस्ततस्ते 9 पुत्रा सुधार्मिकाः विष्णुशक्तिर्नौपम्यां सत्त्वदिक्ता स्थिता मनवन्तरेषु शेषेषु देवस्तेनादितिष्ठते अंशेन तस्य यज्ञेषु यज्ञस्वायम्भुविन्तरे आकोत्यामानसो देव उत्पन्न प्रथमेन्तरे तथा पुनः स वै देव प्राप्ते स्वारोचिषिन्तरे तुषितायां समुत्पन्नो ह्यासिजत्तुषिते सः औत्तमेऽप्यन्तरे देवस्तुषितस्तो पुनस्त वै सत्यायाम भवत्सत्या सत्ये सहस्रोत्तमे तामसस्यान्तरे चैव सम्प्राप्ते पुनरेव हि हर्यायां हरिभिर्सार्धं हरिरेव बभूवः रैवतेऽप्यन्तरे देव सम्भूत्यां मानसो हरिः सम्भूतो रैवते सार्धं देवैर्देववरो हरिः चाक्षुषे चान्तरे देवो वैकुण्ठः पुरुषोत्तमः वैकुण्ठायामसो यज्ञे वैकुण्ठैर्देवते सह
मनवन्तरेत्र सम्प्राप्ते तथा वै वस्तुते द्विजा वामन कश्यपाद विष्णुरदित्यां सम्बभूवः त्रिभिक्रमैरिदान् लोकान् जित्वा येन महात्मना पुरन्दराय त्रैलोक्यं दत्तं निहतकण्टकम् इत्येतास्तनवस्तस्य सप्तमनवन्तरे सुवे सप्तस्वेवावन्वप्राज्ञाभि संवर्धिता प्रजाः यस्माद्विष्टमिदं विश्वं तस्य सत्या महात्मनः तस्मात् साप्योच्यते विष्णुर्विशेषार्धो प्रवेशनात् सर्वे च देवा मनवः समस्ता सप्तर्षयो ये मनुसूनवश्च इन्द्रश्च योऽयं तदशेषभूतो विष्णुरशेषास्तु विभूतयस्ताः इति श्रीविष्णुपुराणे तृतीये अंशे प्रथमोऽध्यायः। अथ द्वितीयोऽध्यायः सावर्णि मनु की उत्पत्ति तथा आगामी 7 मनवंतरों के मनुपुत्र देवता इंद्र और सप्तर्षियों का वर्णन। श्री मैत्रेय उवाच प्रोक्ता नेतानि भवता सप्तमनवन्तराणि वै भविष्याण्यपि विप्रर्षे ममाख्यातुं त्वमर्हसे। श्री पराशर उवाच सूर्यस्य पत्नीं संज्ञा भूतनया विश्वकर्मणः मनुर्यमो यमे चैव तदपत्यानि वै मुने असहन्ते तु सा भर्तुस्तेजश्छायां ययोजवे भर्तुशुश्रूषरुण्यं स्वयं च तपसे ययौ संज्ञेयमित्यथा कश्चात् छायायामात्मजत्रयं सनश्चरं मनुं चान्यं तपतिं चाप्यजीजनत् छाया संज्ञां ददौ शापं यमाय कुपिता तदा नेयमसो बुद्धिरित्यासीद्यत्सु सूर्ययौ ततो विवस्त्वा नाख्याते तयेवारण्य संस्थितान् समादिदिष्टा तदृशे तमाश्वां तपसि स्थिताम् वाजिरोपधरसोथा तस्यां देवावताश्विना जन्यामास रेवन्तं भ्रेतसेन्ता च भास्करः आनिन्ये च पुनः संज्ञां स्वस्थानं भगवन्नवे तेजरस्मन् चास्या विश्वकर्मा चकारः ब्रह्मारोप्य सूर्यं तो तस्य तेजो निशातनं कृतवानष्टमं भागं स विशातात्तव्ययम् यतस्माद् वैष्णवं तेजा शातितं विश्वकर्मणा जाज्वल्यमानमपतद् भूमौ मुनिसत्तमः त्वष्टैव तेजसा तेन विष्णुश्चक्रमकल्पयत् त्रिशूलं चैव शर्वस्य शिविकां धनदस्य च शक्तिं गुह्यस्य देवानां मन्येषां च यदायुधं तत्सर्वं तेजसा तेन विश्वकर्मा विवर्धयत् छाया संज्ञास्तो योऽसो द्वितीय कथितो मनः पूर्वजस्य सवर्णोऽसो सावर्णिस्तेन कथ्यते तस्य मनवन्तरं ह्येतत् सावर्णे कथाष्टमं तच्छृणुस्व महाभागा भविष्यत् कथयामि ते सावर्णिस्तु मनुर्योऽसो मैत्रेय्या भविता तथा सूतपाश्चामिताभाश्च मुख्यश्चाता पितासुरा तेषां गणश्च देवानामेकेको विंशकः स्मृतः सप्तर्षीनपि वक्ष्यामि भविष्यान् मुनिसत्तमः दीप्तिमनुगालभो राम कृपो द्रोणिस्तथा परः मदपुत्रश्च तथा व्यास ऋषशृङ्गश्च सप्तमः विष्णुप्रसादानद्ग पातालान्तरगोचरः विरोचनसुतस्तेषां बलिरिन्द्रो भविष्यति विरजाश्चोर्वरीयाश्च निर्मोकाद्यास्तथा परे सावर्णिस्तु मनोपुत्रा भविष्यन्ति नरेश्वरा नवमो दक्ष सावर्णि भविष्यन्ति मुने मनुः पारामरेचर गर्भाश्च सुधर्माण्यस्तथा धृता भविष्यन्ति तथा देव ह्येकेको द्वादशोकणः तेषामिन्द्रो महावेद्यो भविष्यत् तद्भुजो द्विजः स्तवनोदतिमान् भव्यो वसुरमेधातिथिस्तथा ज्योतिष्मान् सप्तमः सत्यस्तत्रैते महर्षयः धृतकेतुर्दीप्तकेतु पञ्चहस्तनिरामयो पृथुस्रावाद्यजाता दक्ष सावर्णिकात्मजा दशमो ब्रह्म सावर्णिर्भविष्यति मुने मनुः सुधामानो विशुद्धाश्च शतसङ्ख्यास्तथा सुराः तेषामिन्द्रश्च भविता शान्तर्नाम महाबलः सप्तर्षयो भविष्यन्ति येत्ताता क्षणुस्वः हविष्मांसु कृतः सत्यस्तपोमूर्तिस्तथा परः नाभागो प्रतिमोजाश्च सत्यकेतुस्तथैव च सुशिक्षाश्चोत्तमोजाश्च भूरिशेषात् त्रयोदशः ब्रह्मसावर्णिपुत्रास्तु रक्षिष्यन्ति वसुन्धराम् एकादशश्च भविता धर्मसावर्णिको मनः विहङ्गमा कामगमा निर्वाणरतयस्तथा गणस्त्वेके तदा मुख्या देवानां च भविष्यताम् एकैकस्त्रिंशकस्तेषां गणश्चेन्द्रश्च वै वृषः निस्वरश्चाग्निकेताश्च वपुष्मान् घृणिदारुणे हविष्मानन्तगश्चैव भव्या सप्तर्षयस्तथा सर्वत्रगस्सुधर्मा च देवादेदादयस्तथा भविष्यन्ति मनोस्तस्य तनया पृथिवीश्वरा रुद्रपुत्रस्तु सावर्णिर्भविता द्वादशो मनः ऋतुधामा च तत्रेन्द्रो भविता शृणुमेश्वरान् हरितारोहिता देवस्ता सुमनसो द्विजा सुकर्मण् सुरापाश्च दशका पञ्चमेकणा तपस्वी तपश्चैव तपोमूर्तिस्तपोरते तपोधृते द्वितीश्चान्यः सप्तमस्तु तपोधनः सप्तर्षयस्तु मे तस्य पुत्राणपि निबोध मे।